नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। नमः सभाई तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्थ सेवारत शिक्षक शिक्षा केंद्रेण शैक्षिक अनुसंधान विधि विषये आयोज्यमानायाः द्विसप्ताहात्मिकायाः राष्ट्रीय कार्यशालायाः समापन समारोहे तत्र भवतां समेषां हार्दं स्वागतं सुस्वागतम्। ये अस्मिन् अवसरे कार्यक्रमे भाग्यवशात् सम्प्राप्ताः ते अस्माकम् अतिथयः काञ्चीपुरम्तः आगताः आचार्य के वेङ्कटरमणन् महोदयाः एवञ्च सम्मानित अतिथयः वेङ्कटेश्वर वैदिक विश्वविद्यालयस्य कुलसचिवाः मान्याः आचार्याः प्रोफेसर राधागोविन्द त्रिपाठी महोदयाः, विशिष्ट अतिथयः चेन्नईतः आगताः आचार्याः प्रोफेसर कलाई आर्सी महोदयाः, सभा अध्यक्षाः भवन्ति अस्माकं कुलपतयः प्रोफेसर GSR कृष्णमूर्ति महोदयाः, सारस्वत अतिथयः आचार्य प्रोफेसर रमाश्री महोदयाः, सेवारत शिक्षक शिक्षा केन्द्रस्य निर्देशकः प्रोफेसर वेङ्कटराव महोदयाः, शिक्षा संकाय प्रमुखः आचार्य प्रोफेसर लता महाभागा, कार्यशालायाः संयोजकः आचार्य प्रोफेसर R चंद्रशेखर महोदयाः। एतान् सर्वान् महाभागान् सम्प्रार्थ्य कृपया मंचम् अलङ्कुर्वन्तु। अधिमंचम विराजमानान् अतिथिवर्यान् सम्प्रार्थये दीपप्रज्वालनेन सभाम् इमां शुभारम्भं कुर्वन्तु इति। बाद में
धन्यवादः। अधुना मङ्गलाचरणं विधास्यन्ति अस्माकं शोधछात्राः। कृपया आगच्छन्तु। श्रीगुरुभ्यो नमः। हरिः ओम। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेखादसवां मारुतः पृशुनिमातरः शुभञ्जावान विदधे खोजगमयः अग्नि जिह्वामानवः सूरचक्षुषो विश्वेनो देवा अवस गमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम चित्राः स्थिरैरङ्गैस्तुष्टुवागुमशस्तनभिर्व्यासे महि देवहितं जदायुः। हरिः ओम्। धन्यवादः। सम्प्रति समागतानाम् अतिथिनां स्वागतं विदधाति राष्ट्रीयकार्यशालायाः सह संयोजकः डॉक्टर नरसिंहमूर्ति महोदयः। ओम यो भूतं च भव्यं च सर्वं यश्चात् अधितिष्ठति पर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः। अस्यां सभायाम् उपस्थितेभ्यः सर्वेभ्यः विद्वद्भ्यः त्वं समागतेभ्यः सर्वेभ्यः धन्यवादः, स्वागतं च। वयं सर्वे जानीमः अयं कार्यक्रमः 10 दिनात्मक कार्यक्रमः सफलः जातः इत्युक्ते तत्र अस्माकं विश्वविद्यालयानां कुलपतीनां तत्र बहु योगदानं वर्तते। एते महोदयाः अभिनवकालिदासाः, नानाशास्त्रेषु निष्णाताः, महामहोपाध्यायाः, छात्रवत्सलाः, सर्वदा संस्कृतविश्वविद्यालयस्य तिरुपतिस्थविश्वविद्यालयस्य उन्नते अहर्निशं संलग्नाः भवन्ति। एते आचार्याः एतेषां प्रेरणया मार्गनिर्देशेन अयं 10 दिनात्मक कार्यक्रमः सफलः जातः। एवं एतेभ्यः विद्वद्भ्यः JSR कृष्णमूर्ति महोदयेभ्यः पुष्पगुच्छेन स्वागतीकरणाय अस्माकं कार्यशालायाः निदेशकरूपेण वेङ्कटराव वर्याः सन्ति, तान् प्रार्थयामि। एवमेव अस्याः कार्यशालायाः समापनसमारोहे सुदूरात् आगताः अतिथयः मुख्य अतिथयः सन्ति। अस्माकं प्रोफेसर् के वेङ्कटरमणन् महोदयाः सन्ति। एते आचार्याः श्री चन्द्रशेखरेन्द्र सरस्वती विश्वविद्यालयात् समागताः सन्ति। एतेषाम् आचार्याणां बहु कार्यानुभवः वर्तते। एवमेव एते आचार्याः अस्माकम् आह्वानम् अङ्गीकृत्य आगतवद्भ्यः सर्वेषां पक्षतः स्वागतम्। एवमेव एतेभ्यः पुष्पगुच्छेन स्वागतीकर्तुम् अस्माकं कुलपतिवर्यान् प्रार्थयामि। एवमेव अस्मिन् समापन समारोहे समागताः चेन्नईतः डॉक्टर कलाई RC महाभागाः
एताभ्यः कार्यानुभवः अनुसन्धानक्षेत्रे एवमेव शोधपत्रिकाणां या शोधछात्राणां बहु तेषाम् अनुसन्धानसमापने बहु कार्यानुभवः वर्तते। एताभ्यः अस्माकं कार्यालयपक्षतः विश्वविद्यालयपक्षतः स्वागतीकरणाय अहं प्रार्थयामि। अस्माकं कुलसचिवाः अस्माकं रमाश्री महोदयाः प्रार्थयामि। एवमेव अस्मिन् समापनसमारोहे सारस्वती अतिथिरूपेण विराजमानाः सन्ति। अस्माकम् आचार्याः राधागोविन्द त्रिपाठी महाभागाः सन्ति। एते आचार्याः सर्वेपि जानन्ति अस्मिन् विश्वविद्यालये बहुवर्षाणि कार्यं कृत्वा इदानीमेव वैदिक विश्वविद्यालये कुलसचिवरूपेण नियुक्ताः सन्ति, कार्यरताः सन्ति। इदानीम् एतेभ्यः आचार्येभ्यः पुष्पगुच्छेन सम्मानं कर्तुम् अस्माकं चन्द्रशेखरवर्यान् प्रार्थयामि। एवमेव अस्मिन् समारोहे समागताः सम्मानित अतिथिरूपेण अस्माकं विश्वविद्यालयस्य कुलसचिवाः सन्ति, रमाश्री महाभागाः। तासां सम्मानं कर्तुम् अस्माकं संख्याया प्रमुखाः लता महाभागां प्रार्थयामि, पुष्पगुच्छेन सम्मानं कुर्वन्तु, स्वागतं कुर्वन्तु। एवमेव 10 दिनानि अत्र स्थित्वा अहर्निशं कार्यशालायाः निर्देशकरूपेण अयं कार्यक्रमः अनुसन्धानविधिविषये यः कार्यक्रमः जातः तस्य आधारः तत्र सम्पूर्णकार्यम् अहर्निशम् अत्रैव उपविश्य सम्यक् परिशीलितवन्तः, सञ्चालितवन्तः अस्माकं निदेशकमहोदयाः सन्ति, प्रोफेसर् वेङ्कटराव महोदयाः। तेभ्यः सम्मानं कर्तुम् अस्माकं बहिस्तात् आगताः अस्माकं विश्वविद्यालयस्य कुलपतिवर्यान् प्रार्थयामि, पुष्पगुच्छेन सम्मानं कुर्वन्तु इति। एवमेव अस्माकं शिक्षाविभागस्य संघप्रमुखाः लता महाभागाः, ताभ्यः पुष्पगुच्छेन सम्मानं कर्तुम् अस्माकं कुलसचिवाः रमाश्री महाभागां प्रार्थयामि। एवमेव अस्याः कार्यशालायाः संयोजकरूपेण स्थिताः अस्माकम् आचार्याः चन्द्रशेखरवर्याः, एतेभ्यः पुष्पगुच्छेन स्वागतं कर्तुम् अस्माकम् अतिथिरूपेण समागताः, मुख्य अतिथिरूपेण समागताः वेङ्कटरमण महाभागान् प्रार्थयामि। धन्यवादः। तदनंतर कार्यक्रमः जयंत महाशय पश्यन्ति।
धन्यवादः। सम्प्रति राष्ट्रीयकार्यशालायाः सम्पूर्णप्रतिवेदनं प्रस्तुतं कुर्वन्ति सेवारत शिक्षकशिक्षाकेन्द्रस्य निर्देशकाः छात्रपोषकाः प्रशासकाः अनुसन्धाने कृतभूरि परिश्रमः आचार्य प्रोफेसर वेंकटराव महोदयः। नमस्सभायै श्रीगुरुभ्यो नमः। वागर्ताविव सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्यतन कार्यक्रमस्य वैशिष्ट्यं भवन्तः सम्यक् जानन्ति। केवलम् अद्यतन कार्यक्रमस्य वैशिष्ट्यम् इति नास्ति। अत्र भवन्तः पश्यन्ति चेत् राष्ट्रीयसंस्कृतविश्वविद्यालय तिरुपतितः शैक्षिकानुसंधान विधि विषये द्विसप्ताहात्मिक राष्ट्रीय कार्यशाला फेब्रवरी 29 आरभ्य 10th पर्यन्तम् अत्र स्थापितमस्ति। प्रतिदिनम् अत्र शोधछात्राः भवन्तु, ये भागग्राहिणः भवन्ति, असिस्टेंट प्रोफेसर्स् भवन्तु, सर्वे प्रतिदिनं सम्यक् रूपेण आगत्य कार्यक्रमस्य सफलः जातः भवति इति मम अभिप्रायः अस्ति। एवमेव कार्यक्रमस्य अस्य अध्यक्षाः माननीय कुलपतयः प्रोफेसर JSR कृष्णमूर्ति महोदयाः, एवमेव समारोहस्य मुख्यातिथयः श्री चंद्रशेखर सरस्वती विश्वमहाविद्यालयस्य संख्याय प्रमुखाः प्रोफेसर K वेंकटेश्वरन् महोदयाः, एवमेव अस्माकं विश्वविद्यालयस्य कुलसचिवः प्रोफेसर RJ रमाश्री महाभागाः, कार्यक्रमस्य गौरवातिथयः अस्माकं मित्रमणयः श्री वेंकटेश्वर वेद विश्वविद्यालयस्य कुलसचिवः आचार्य राधा गोविंद त्रिपाठी महोदयाः, एवमेव प्रोफेसर कलैरसी महोदयाः, शिक्षा संकायस्य अध्यक्षाः आचार्याः N लता महोदयाः, शिक्षा विभागस्य अध्यक्षाः आचार्याः K कादम्बनी महोदयाः, कार्यशालायाः संयोजकाः आचार्यः R चंद्रशेखर महोदयाः, कार्यशालायाः सहसंयोजकाः आलोक महोदयः, जयंत महोदयः, आदिन नायक महोदयः, लक्ष्मण महोदयः, एवमेव उमा नरसिंह महोदयाः सन्ति। अन्ये अतिथयः सम्माननीयाः प्रतिभागिनः शोधछात्राः कार्यक्रमेऽस्मिन् भवतां सर्वेषां हार्दं स्वागतम्। शैक्षिकानुसन्धान विधि विषये समायोजितायाः अस्याः द्विसप्ताहात्मिक कार्यशाला आयोजिताः सन्ति। समापन समारोहण कार्यक्रमे सर्वे वयम् अत्र समावेताः। राष्ट्रीय संस्कृत विश्वविद्यालयस्य सेवारत शिक्षक शिक्षा केन्द्रस्य निदेशकत्वेन अहं भवतां सर्वेषां कृते हार्दिकं स्वागतं कर्तुं महान्तं सन्तोषम् अनुभवामि। एवमेव अत्र टोटल प्रोग्राम 40 सेशन्स रूपेण विभज्य 10 रिसोर्स पर्सन्स चयनं कृत्वा एकैकस्य रिसोर्स पर्सन कृते 4 सेशन्स दत्तमस्ति। तदनुगुणं तेषां कस्मिन् विषये तेषां प्रावीण्यम् अस्ति इति विचिन्त्य सेलेक्शन कृत्वा तत्र रिसोर्स पर्सन्स कृते तत्र दत्तमस्ति। एवमेव प्रोफेसर्स अत्र 10 अध्यापक तथा रिसोर्स पर्सन सन्ति। प्रोफेसर PN शास्त्री महोदयः, प्रोफेसर निर्मल ज्योति महोदयः, T शारदा महोदयः, KVSN मूर्ति महोदयः, नीलाभ तिवारी महोदयः, प्रोफेसर R यशोदा महोदयः, प्रभुशंकर महोदयः, प्रोफेसर R कदिरवन महोदयः, प्रोफेसर N कलयारसी महोदयः, प्रोफेसर लावण्य कुमारी कृषि विश्वविद्यालय तिरुपति, एवं 10 रिसोर्स पर्सन्स अत्र चयनं कृतमस्ति। एवमेव 4 सेशन्स प्रतिदिनं 4 सेशन्स भवति। प्रातः काले सेशन् द्वयं भवति, अपराह्ने सेशन् द्वयम् अस्ति। एकं क्षणमपि वृथा न भवति। छात्राः अत्यन्त उत्साहेन तत्र सम्यक् श्रुत्वा बहु ज्ञानार्जनं कृतवन्तः इति वक्तुं तत्र सन्देहः एव नास्ति। अस्य कार्यक्रमस्य संक्षिप्तरूपेण सारः वक्तुम् इच्छामि। तद् आङ्ग्लभाषायां वदति चेत् सर्वेषां कृते मीडिया जनानां कृते उपयोगः भवति इति आङ्ग्लभाषायां लिखितमस्ति। तदेव सूचयामि। As we gather here today for the valedictory session of
10-day workshop on educational research methodology. It is with a sense of accomplishment and pride that I address you. For the past days, we have embarked on a journey of exploration, learning, and growth in the field of educational research methodology. This workshop has provided us with a rich tapestry of knowledge, insights, and practical skills that will undoubtedly shape our future endeavors in educational research. Throughout the workshop, we had a privilege of learning from esteemed experts in the field, each session carefully designed to enhance our understanding of various aspects of educational research methodology. Let us reflect on the key learning outcomes from each session. First session, Professor P.N. Shastri, ex-VC, Central University, Sanskrit University, Delhi. They were enlightened us on the need and importance of educational research, emphasizing its role in informing policy making, driving innovation, and addressing contemporary challenges in education. अयं विषयं पुरस्कृत्य बहु सम्यक् रूपेण उक्तवन्तः. द्वितीयः रिसोर्स् पर्सन् अस्ति प्रोफेसर् एम् निर्मलज्योति मैडम गारु, महिला यूनिवर्सिटी तिरुपति. She explored the fundamental aspects of educational research, providing insights into its meaning, characteristics, and systematic steps involved, essential for conducting scholarly inquiries effectively. Delved deeper into qualitative research methods covering phenomenology, ethnography, and case study, enabling us to employ these approaches effectively in our research endeavors. Tritiyaha resource person, Professor D. Sharada from Mahila University, Tirupati. She focused on research problem formulation, equipping us with the skills from frame research questions purposefully, addressed errors in conducting research, ethical consideration, and strategies to avoid plagiarism, emphasizing integrity and rigor in our research endeavors. Guided us through research report writing, providing general guidelines for formatting, language, and style, with a focus on abstract writing. Another wonderful resource person, Professor KVSN Murthy. He came from SCSVMV, Kanchipuram, Tamil Nadu. He explored hypotheses and variables, delving into their meaning, importance, sources, and characteristics crucial for ensuring research validity and reliability. Focused on research proposal essentials, helping us understand the meaning, necessity, and format of research proposal, crucial for effectively communicating research intentions. Another अस्माकं संस्कृत फील्ड मध्ये एकः रिसोर्स पर्सन आगतः, तस्य नाम प्रोफेसर नीलभ तिवारी. He is from Bhopal. He delivered into qualitative research methods covering grounded theory and narrative analysis, providing advanced insights into qualitative research techniques. Guided us through qualitative research methods, exploring historical, developmental, and causal comparative approaches, enhancing our ability to design and conduct empirical studies effectively. Explored concepts related to inferential statistics, enabling us to make informed inferences from our research data. Next, another important resource person, Professor R. Yashoda. She came from Dravidian University, Kuppam. He elucidated the various types of research, providing a comprehensive understanding of each type and its relevance in educational research. He explored experimental methods covering their meaning, assumptions, and various types, empowering us to design and conduct experimental studies in educational research. Next, actually, we have selected one senior resource person, Professor D. Kumaran. Instead of his place, one wonderful resource person came and he explained. His name is
Prabhu Shankar from Tamil Nadu. He delivered into scales of measurement and standard scores, providing a deeper understanding of measurement scales and their applications. Guided us through descriptive statistics, focusing on measures of variability, enhancing our ability to analyze and interpret data effectively. And another important resource person from Tamil Nadu are Kadirevan. He is having a very good academic background. He usually, generally, every year he visited some foreign countries. But he has taken the important topics, explored correlation, regression, discussing their meaning, types and applications, empowering us to explore relationships and predict outcomes in our research. ఈ విషయం అధికృత్య సమ్యక్ రూపేణ బోధితవంతం. Another wonderful and I can't express in words one resource person. Her name is Professor N. Kalairasi. Now she is on the dais. I would like to say emerite professors. She explained, I can't express in words. Students has given such a compliment to her. Okay. Madam has delivered into the normal probability curve, providing insights into its concept, properties and applications essential for interpreting data distribution in educational research. Guided us through parametric tests, covering assumptions and applications of tests such as t-test and z-test, enhancing our understanding of parametric statistical tests in educational research. Explored inferential statistics, focus on the f-test and its application, essential for analyzing variance in educational research. Lastly, is a well-versed one more resource person. Her name is Professor Lavanya from Agriculture University, Tirupati. She has provided hands-on experience in data analysis, allowing us to apply our knowledge and skills in real-world research scenarios, enhancing our proficiency in data analysis and techniques. In conclusion, this workshop has been transformative experience, equipping us with the knowledge, skills and confidence to conduct meaningful research in the field of education. I extended my heartfelt gratitude to all speakers, participants and organizers for their invaluable contributions to the success of this workshop. Let us carry forward this spirit of inquiry and collaboration instilled in us during this workshop and continue to make significant contribution to the field of educational research. I am very glad to inform you that the workshop has got a phenomenal response from all cadres across the country. I would like to say in this context, from Jammu, Subhashish and Madan Mohan Singh, they have come as a resource as a participants, and from Puri, Pratyunjay Chakravarti and Sushant Hota. From Guruvayur, Vidyadhar and Prabha Pasit. And Mumbai, Dr. Fani Prasad, Priyanka. From Mumbai, Prani Prasad and Priyanka Shit, he came from Ramtech University, Maharashtra, as a research scholars. This is the best example how our students are expanded from Kashmir to Kanyakumari. The best example. Okay, this is a geographical coverage of the participants. Totally 75 members are participated in our research program. From in a geographical aspects, Andhra Pradesh 47, Assam 1, Jammu and Kashmir 2, Jharkhand 1, Karnataka 3, Kerala 1, Madhya Pradesh 1, Odisha 5, Rajasthan 1, Tamil Nadu 1, Uttarakhand 1, West Bengal 11. Ahatya 75 participants had participated in this workshop. Totally 75. And on behalf of the organization committee, I extend a heartfelt gratitude to all speakers, participants and organizers of their valuable contributions to the
success of our educational research methodology workshop. Special thanks to our esteemed speakers of sharing their expertise and insights. To the participants, thank you for your active participation and enthusiasm. To the organizing team, thank you for your hard work and dedication. Together we have created a vibrant learning environment that will surely impact our future research endeavors. Let us carry forward the knowledge gained and continue to strive for excellence in educational research. Thank you. एवमेव अत्र मुख्यविषयः एवमस्ति, एवं रूपेण अयं कार्यक्रमः सफलः भवति इति निस्सङ्कोचेन वक्तुम् आनन्दम् अनुभवामि. कारणं किं भवति, अत्र अस्माकं विश्वविद्यालयस्य ये अधिकारिणः सन्ति, यदि पृच्छति चेत् झटिति प्रोवैड् कृतवन्तः. विशिष्य अस्माकं कुलपतयः GSR कृष्णमूर्तिमहोदयः सर्वदा प्रेरणभूताः भवन्ति. तेषां प्रेरणद्वारा एव एतत् सफलः भवति इति वक्तुम् आनन्देन वक्तुमिच्छामि. एवमेव अत्र मञ्चे विराजमानाः सन्ति. एते यथा कुलपतयः सन्ति तथैव भवन्तः अपि भवितुम् अर्हन्ति. कथा सम्यक् रूपेण अधीत्य सम्यक् रूपेण भवतां ट्रैक् एजुकेशनल ट्रैक् भवति चेत् तद्वत् अस्माकं शोधछात्राणां कृते अयं कार्यक्रमः अत्यन्त उपयोगः भवति. कारणं किं भवति, एकमासात् पूर्वमेव अस्माकं डिपार्ट्मेण्ट् मध्ये कोर्स् वर्क् समाप्तं जातं. तस्मिन् संवत्सरे 50 अधिकछात्राः शोधछात्राः सन्ति. तेषां कृते हाउ टू सेलेक्ट द प्रॉब्लम, हाउ टू डू द डेटा एनालिसिस, what is meant by educational research. They have gained excellent knowledge. There is no doubt at all. I would like to say, proudly say, in front of us, in front of you, thank you. एवमेव अयं कार्यक्रमः सफलः भवति. आगामिकालेपि इतोपि सम्यक् रूपेण अस्माकं कुलपतिवर्याणाम् आध्वर्येण चालयामः इति उक्त्वा विरमामि. विस्तरात् धन्यवादः. कार्यशालायाः प्रतिवेदनं दत्तवद्भ्यः प्रोफेसर वेंकटराव महोदयेभ्यः धन्यवादः. सभायाः मुख्य अतिथयः सुदूर काञ्चीपुरमतः आगताः श्री चन्द्रशेखरेन्द्र सरस्वती विश्वमहाविद्यालयस्य विज्ञान तथा शिक्षा शाखायाः संकाय प्रमुखः नानाशास्त्रे निपुणः आचार्य के वेंकटरमणन् महोदयाः प्रार्थ्यन्ते स्वीय भाषणेन अस्मान् उद्बोधयन्तु. Shri Gurubhyo Namaha. By offering my humble pranams, the lotus feet of Pujya Shri Vijayendra Saraswati Swamigal, Panchikamakoti Peetam. Start a brief note on role of information technology in doing research in the field of education. Before starting my talk, I would like to offer my namaskarams to Honorable Vice Chancellor Sir and all the learned dignitaries on the stage and off the stage. Namaskarams to all. I am an odd man out. I can't speak Sanskrit, but I'm very happy, like I'm coming from Sri Chandrasekharendra Saraswati Vishwamahavidyalaya, the first formed private deemed university in the state of Tamil Nadu, established in the year 1993. We have very old, rich Sanskrit and Indian culture department in our university. And also we have engineering, science, technology and management. So our place is a blend of science, tradition, technology and traditional medicine. We have Sri Jayendra Saraswati Ayurveda College, Chennai. So used to mingle with variety of people, like people who are working in the field of science, who do research and publish papers, people from engineering and technology background who do research and give product,
people from languages who do research and publish books, and we have people from traditional medicine who get funds from CCIR, Indian like Ministry of Ayush, and then they treat patients which can't be cured by Western medicine. So it's a different platform altogether. So having come from such a background, I was listening to the various topics offered to you during today's workshop, starting from policy, role of research in policy making, and then fundamentals, report writing, hypothesis, more emphasis on hypothesis, and then I think mostly few last 5 or 6 topics I was telling was on statistical research. See, like how to, the very important part, like you collect data, but how to interpret, nobody knows, and how to use mathematics, how to use statistics. So the data interpretation and other forms were also explained. But I was wondering, there was no session on information technology because see, we cannot say like no, we are very confined, we are in a confined atmosphere, we are like a air bubble, we are different from others. Will not work. That is my, maybe I may be wrong, but I wanted to convey here. See, we want to compete with globally, correct? See, recently, maybe 5 years back, when I went to Vietnam National University for some doing some research, collaborative research, people from South, there was a department called the Department of Southeast Asian Studies in Vietnam, and they are telling we have lot of manuscripts, and our own traditional people, you know, they used to write in Cham language, CHAM, Cham. We have a lot of manuscripts, but there are only 40,000 people from that background who live in Vietnam, that old traditional people. And they are telling most of them, they know how to speak, they do not know what is there. And North Carolina University, America, is funding, and then they are trying to translate. These people are going there, and then they are telling we are collaborating with America and we are trying to do some. When we were discussing, I was wondering. Then I thought, okay, I will also go back and speak to our people. They gave some manuscripts and other things, because in that country, manuscripts will be in the home. The people will be having the manuscript. The researcher has to go to each and every home and he has to find. They are not giving, like there is no collection. They feel it's a treasure. So one professor by name Professor Krishna, he is a Vietnamese, his Sanskrit name is Krishna. So he was a very active researcher there. So I told I will go back, I will just speak to my people, and then if it is possible, we can have some collaborative research, and you can fund, we can translate. So that's what I told. Then I came, and then I was discussing with a few of our people, and they also told it's very difficult, we could not recognize it. Last week, I was there. So as part of my scientific research, I am doing research in physics as well as in education. So I just went there for doing some nanotechnology research with the Hong Kong University, and as part of that, I was for 2 days, I went to Vietnam. I asked the same professor, what about, I feel few members have come forward to translate. So what about professor? Sir, nowadays we are not believing human beings. You are not at all required. A chat bot we are preparing, a robo we are preparing, and then it will tell. It may try to tell what is there. So now the technology is going in that direction. So previously when we were doing research, you all might have done research, you know, you might have taken a lot of pain in collecting literature. You go to library, write so many things, pages and pages, so many abstracts, show it to your guide, and guide may reject 90% and may say only 10% is fine. So you have to spend more time. That means availability of resources are limited. You have to go somewhere and you have to do. Are you doing that now? Now Google University has come. So now you are typing in Google, whether you don't know whether it is correct or not, but you are doing that. So it lists many journals. At least
Even full paper, if full paper is not accessible, you are able to see the abstract and then you are able to read something. That is also old now. You have to read everything, Now the machine is making you lazy. There are so many AI, artificial intelligence tools. You have to type, I want to do research in the mindset analysis of people speaking Sanskrit, something. And if you tell something, it gives you in last 5-10 years what are the leading research papers published in that area, and it gives you paragraph by paragraph along with proper references. So that means why are you not availing that opportunity? So that is not research, that helps you to enhance. So what I thought was like this artificial intelligence, it's like preparing a machine with human intelligence. Of course, very critical. There are a lot. You have to monitor that. That is very important. Without monitoring, you cannot do it. So, but if you can learn those technologies, like now, can you keep a mobile phone with a 2G connection now? No. So we are able to adapt wherever it is luxurious and convenient for us. When it comes to research, we will say, no, scientific research is different and we cannot do research. So it should not happen. So what you can do is, you can, sir, I have a request for Honorable Vice Chancellor, because it is not so easy to conduct nowadays after COVID pandemic and all, everybody is doing webinar. It is very difficult to sit for 2 weeks and to listen to so many talks and providing academic freedom to faculty members. It's not a joke now. So, sir, you have done a tremendous job. So, I request you to conduct one international workshop on educational research, because people in Poland, everywhere you have Department of Oriental Studies. People are working on it. So some resource persons through online mode, they can also share what type of work they are doing. And we will be able to understand what is going on. Nothing will be there, but the way how they promote, you will be doing wonderful work, but you are not promoting it. That may be the scenario. So what I suggest you is, try to publish in high impact factor journals. So I was just going through few citation indexes. So in science, we publish with SCI, Science Citation Index journals. For languages, you will be going with the Social Science Citation Index, and then Arts and Humanities Citation Index, right? So you know that RRR movie, I think, Not to song, that RR is very much linked with educational research as far as journals are concerned. See, there is one journal, RER, Review in Educational Research, highest impact factor, 13. For science, it is different. 70, 80s are there. We have published with the 17, 15 and all. No problem. But, this RER, and then RRE, Reviews in Research in Education, and then ER, Educational Research. These are all premier journals. They are all in Q1. You have to publish in Q1. See, when the country gives you ranking, they don't differentiate like language university, education university and all. Common frameworks are there. So, if we publish in Q1 or Q2 journals, first quartile or second quartile, and that too if the institute can encourage by providing article processing fee, if it is accepted in Q1 and Q2, because if you publish in open access in Q1, Q2, immediately that full paper will be available for everybody to read. So your citation index will go. People will try to read your paper, they will try to cite. The citations are important. H index of the university is important. And the number of publications in Q1 and Q2. Nowadays, the government has announced one quantum mission, very big project, 10 crore, 15 crore, 20 crore, we are ready to give. But the conditions what they are giving, your institute H index should be this much. The number of Q1 journals should be this much. Minimum 20 faculty members should be in that range. So many parameters to filter. So what I am telling is, to compete globally, see, when we are doing so much work globally, in order to just promote and see that everybody understands the quality of the work that we are doing here, I strongly urge you to make a note of the role of, you please go and read so many papers. What is the role of AI in doing research?
definitely I can say that NEP 2020, has given more emphasis on educational technology. So without educational technology, like it's not no more OHP sheets. Are we doing with OHP sheet? Are no more PPTs now? So lot of simulations. When you prepare data with so many freely available softwares, you yourself, like how to send email, how to prepare PPTs. These have become very common now. The 21st century skills, because you are going to train the student teachers, and in turn they are going to teach the students. And those students are technologically advanced than us. So we should know and we should learn the 21st century skills, and we should try to impart, and then we should try to inculcate these type of open softwares. Maybe some other workshop the same institute in future may organize, and you can also try to know those things. So that will be very much useful for you. Like you can simulate your projections. Interpretation you are giving using SPSS you will be doing. Same thing. My results are simulated. So computational method. So this type of role of information technology makes you to do interdisciplinary research. Definitely you have to go and sit with computer science people, psychology people. So psychology, education, language, computer science, all together. Maybe that is the trend where it is going. And I hope whatever basics and whatever methods that you have taken are studied and understood here. If you try to top up those things with some technological advancements, it will save your time. At the same time, it will end up with very good publications, and that will be useful to the society also. Like entire world will try to listen to us. So with this brief note, I once again congratulate the organizers for taking pain in organizing such a beautiful workshop. And then so it's very difficult to sit. All are working people from morning to evening. It's very difficult. And by the way, when you introduced all the resource persons, we could understand that they have definitely made you like to sit and listen without pain. So I think the workshop definitely it will give a very good take home message for all the people. So wish you all the best. Thank you. महोदयः सम्यक्तया अस्मान् उद्बोधितवन्तः। महोदयेभ्यः धन्यवादान् व्याहरामि। साम्प्रतं सम्मानित अतिथयः श्री वेङ्कटेश्वर वैदिक विश्वविद्यालयस्य कुलसचिवाः, प्रातः स्मरणीयाः मम गुरुवर्याः, शिक्षाशास्त्रे निपुणाः, अनुसन्धानकार्ये कितभूरि परिश्रमाः, प्रशासनकार्ये दक्षाः आचार्यान् राधागोविन्द त्रिपाठी महोदयान् अनुरुन्धे स्वीय आशीर्वचोभिः अस्मान् अनुगृह्णन्तु इति। चलाधीशं श्रियाध्यासितवक्षसं श्रीमन्दारं श्रीनिवासमहं नाथ समारम्भं नाथ यामुनमध्यमाम् अस्मत् आचार्यपर्यन्तं वन्दे परम्पराम्। नमः। कार्यशालायाः अस्याः समापनसमारोहे अध्यक्षं वक्षन्ति राष्ट्रीयसंस्कृतविश्वविद्यालयस्य अस्य समादरणीयाः कुलपतयः, महान्तः कवयः, गुरुकल्पाः, आचार्याः GSR कृष्णमूर्ति महोदयाः। कार्यक्रमस्य अस्य मुख्यातिथयः श्री चन्द्रशेखरेन्द्र सरस्वती विश्व महाविद्यालयस्य शिक्षा संकाय प्रमुखाः आचार्याः के वेङ्कटरमणन् महोदयाः तथा अद्यतन समापन कार्यक्रमस्य विशिष्ट अतिथयः आचार्याः एन् कलै आर्षि महोदयाः,
मम गुरवः शिक्षासंकाय प्रमुखाः आचार्याः एन् लता महाभागाः तथा शिक्षक केन्द्रस्य निदेशकाः अत्यन्तं सक्रियाः क्रियाशीलाः मित्रमणयः आचार्यः पी वेंकटराव महोदयाः एवं अस्याः कार्यशालायाः समायोजकाः आचार्याः आर चंद्रशेखर महोदयाः एवं संपूर्ण कार्यशालायाः पृष्ठभागे सन्ति अस्माकं प्रिय कुलसचिवाः आचार्याः आर्जे रमाश्री महाभागाः भवद्भ्यः सर्वेभ्यः मदीयान् प्रणामान् विज्ञाप्य अत्र उपस्थितान् आचार्यान् सर्वान् नमस्कृत्य छात्रान् सर्वान् च अभिनन्दामि किं च अस्याः कार्यशालायाः ये भवन्ति सह समायोजकाः तेभ्यः सर्वेभ्यः अपि मदीयाः नमस्काराः। अतः एतादृशी कार्यशाला अद्य सफला वर्तते इत्युक्ते सम्पूर्णगणस्य सम्पूर्णसमूहस्य एव एफर्ट्स् वर्तते इति सुतरां वयं जानीमः। अतः सर्वेषां सहयोगेन एतादृशी कार्यशाला सफला वर्तते यत् आदौ तावत् अस्माकं निदेशकमहोदैः स्वकीय प्रतिवेदनसमर्पणे तैः प्रस्तुतमस्ति। शैक्षिकप्रविधेः विविधविषयान् अभिज्ञातुम् एषा कार्यशाला आयोजिता आसीत्। अद्य तावत्तु समापनसमारोहः इदानीं जायमानः वर्तते। वस्तुतः एतादृशी कार्यशाला सर्वथा विभागे अस्मिन् विशेषतः शिक्षा विभागे सर्वथा क्रियमाणा वर्तते यतः अस्माकं सर्वेषां बैकग्राउंड भवति संस्कृतं विशेषरूपेण संस्कृतम् अस्ति। संस्कृतम् अधीत्य अनन्तरं शिक्षाशास्त्रम् अधीत्य कदाचित् अध्यापयन्तः सम्प्रति केचन छात्राः अपि अधीयानाः वर्तन्ते। अस्मिन् सन्दर्भे अस्याः कार्यशालायाः महती आवश्यकता वर्तते। केवलं शोधछात्राणां कृते न अपि च अस्मादृशाणां सर्वेषाम् अध्यापकानाम्। अतः यदा अहम् अत्र आदौ प्रविष्टः तदानीं मैडम आचार्य एन् कलै आर्षि महोदयाः अत्र उपविष्टाः आसन्। ताभिः सह यदा मया सम्पर्कः कृतः I have cleared some doubts that from her। अर्थात् समेषामपि केचन सन्देहाः भवन्ति परन्तु अवसरः न भवति तान् च सन्देहान् दूरीकर्तुम्। अयं कश्चन तथा उपयुक्तः प्लाट्फार्म् भवति, अवसरः भवति येन अस्माभिः सन्देहाः दूरीकर्तुं शक्यन्ते। प्राय अस्यां कार्यशालायां ये भागं गृहीतवन्तः ते प्राय सर्वे स्वकीय सन्देहान् दूरीकृतवन्तः स्युः इति अहं चिन्तयामि। अल्पीयसि काले अपि मया केचन सन्देहाः दूरीकृताः सन्ति। रिसर्च मेथडोलॉजी इति यः सन्दर्भः भवति कुतः असकृत् अत्र न्यूनता अस्माभिः अवलोक्यते अनुभूयते इत्युक्ते बिकास् ऑफ एटीट्यूड। शोध पद्धतिम् अभिज्ञातुम् अभिवृत्तिः आदौ स्यात्। यदि अभिवृत्तिः न भवति तर्हि तदनु अध्ययनं न भवति। एटीट्यूड आदौ भवति चेत् सुतरां मया ज्ञातव्य अयं च विषयः, शोधप्रविधिः मया ज्ञातव्यः। एतद् आदौ एटीट्यूड न भवति चेत् सुतरां तत् नैव अनुकरोति अध्ययनम्। अतः अभिवृद्धि इतः वयं शिक्षाशास्त्रे वयम् अध्यापकाः अथवा छात्राः शोधछात्राः, अतः आदौ अस्माकं स्यात् सानुकूला अभिवृत्तिः अभिज्ञातुं शोधपद्धतिं। तदनु यदा अभिवृत्तिः भवति तदनु स्वतः अस्माभिः अध्ययनं करणीयं भवति।
वाट् इस् रिसर्च् मेथडालजि इति अस्माभिः अध्ययनं करणीयं भवति। एवं केवलम् अध्ययनेन इदं कार्यं न समाप्यते, ततः परम् अभ्यासः स्यात्। यत् प्राय एतेषु दिनेषु भवद्भिः सर्वैः अभ्यासः कृतः स्यात्। निरन्तरम् अभ्यासः भवति चेत् तत् सुतरां सन्देहः दूरीभूताः भवन्ति। Even though we have completed 2 decades, till that we have many doubts. अतः निरन्तरम् अध्ययनं स्यात्, कंटिन्यूस अध्ययनं स्यात्। अध्ययनं भवति चेत् तत्र सन्देहः सुतराम् अस्माकं पुरतः आयाति। सन्देहः आयाति चेत् सुतरां कमपि विषयविशेषज्ञं प्रष्टुं वयं किम् अग्रे गच्छामः। अतः अध्ययनं स्यात्, अध्ययनानन्तरम् अभ्यासः स्यात्। अभ्यासेन किं भवति, क्रमशः किं तत् अस्माकं सन्देहः दूरीभूतः भवति। केवलम् अभ्यासेन कार्यं नैव चलति, अभ्यासेन सह स्यात् तस्य कौशलविकासः, संवर्धनं। कौशलं सुतरां संवर्धनीयं, because the present, not government, the present education system emphasizes on skill development. अतः स्किल कौशलं कथं संवर्धनीयं तदर्थम् अस्माभिः निरन्तरं चिन्तनं करणीयं भवति। अभ्यासः स्यात्, अभ्यासेन सह कौशलसंवर्धनाय अस्माभिः चिन्तनीयं भवति। इति वा इदम् अस्ति सोशियल् सैन्स् रिसर्च्। यत् पूर्वं मैडम् अपि कथितवती अस्ति, there is hell and heaven difference between that social science and that pure science and social science. प्रकृत विज्ञाने यत् अनुसंधानं क्रियते तत् अनुसंधानं साक्षात् तस्य परिणामः अस्माकं पुरतः भवति। परन्तु सोशियल साइंस यत्र अस्माभिः सामान्यरूपेण अनुसंधानं क्रियते वा कार्यते तस्य नो यूज ऑफ मैक्सिमम, नो यूज ऑफ सोशल रेलिवेंस, परन्तु क्रियते टू अवार्ड डिग्रीज और टू गेट डिग्रीज। अतः तत् सोशल रेलिवेंस कथं स्यात्, सामाजिक प्रासंगिकता कथं भवेत्, तदर्थम् अस्माभिः विशेषरूपेण दृष्टिः देया। अर्थात् यदा पूर्वं आचार्यैः कथितमस्ति, after completion of coursework we have started this program because it helps to the scholar while selecting the problem. अतः शोधछात्राणां कृते कथं, शोधछात्राः कथं तावत् समस्यायाः चयनं कथं कुर्युः, सा महती समस्या अस्ति। वस्तुतः तत् किं भवति, हिंदी में बोलते हैं जिसको नींव, आधारशिला भवति। समस्यायाः आधारशिला भवति सिलेक्शन ऑफ द प्रॉब्लम। कथं सिलेक्शन करणीयं, समस्यायाः कथं चयनं करणीयं, तत्र आदौ शोधछात्रः नैव जानाति। कथंचित् मार्गदर्शकस्य भवतु, कथंचित् ज्येष्ठानां मित्राणां अग्रजानां मार्गदर्शनेन भवतु, कथंचित् सः समस्यायाः चयनं करोति चेत् अनन्तरं जाले पतति। हाउ टू कैरी आउट द रिसर्च। अतः अयं तावत् कश्चन अवसरः, समुचित अवसरः परिकल्पितः कुलपतिभिः एवं तत्र शिक्षा केन्द्रस्य निदेशकैः। आफ्टर कंप्लीशन ऑफ कोर्स वर्क एषा कार्यशाला आयोजिता अस्ति, येन ये शोधछात्राः विशेषरूपेण भवन्ति तेषां कृते अयं कश्चन प्रकृष्टः अवसरः अस्ति, हाउ टू सिलेक्ट दी प्रॉब्लम्स। समस्या चयनं सम्यक् रूपेण जानन्ति चेत्, चयन प्रक्रियां सम्यक् जानन्ति चेत् अभिवृत्तेः अनुसारं, न तु बाय फोर्स, समस्यायाः चयनम् अभिवृत्तिम् अनुकुर्वन्ति चेत् सुतराम् अग्रे कदापि समस्या न भवति, अनुसंधान समाप्तिं यावत्। तत् अस्माभिः किञ्चित् चिन्तनीयं, तदर्थम् अस्माभिः परिश्रमः अपि करणीयः भवति। एवं अनुसंधान समय विशेषरूपेण कालयापनं बहुधा क्रियते। अस्माभिः कालयापनं कृतमस्ति, सर्वैः क्रियते, परन्तु I want to have what you have, please show the way। तथा स्यात् अभिवृत्ति। What I want to have, what you have, please show the ways।
अतः तथा अभिवृद्धिः भवति चेत् अस्माकं सुतरां किं भवति, पुरोगतिः भवति। अतः तथा अस्माभिः चिन्तनीयं सर्वथा। यदि वा विश्वविद्यालय अनुदान आयोगद्वारा वर्षत्रयं परिकल्पितमस्ति, तथापि वर्षत्रयं महत् वर्तते अनुसन्धानं समापयितुं विथ प्रॉपर नॉलेज ऑफ रिसर्च मेथडोलॉजी। अतः प्रत्येकं क्षणस्य यथा सम्यक् विनियोगः स्यात् तदर्थं सर्वैः अनुसन्धातृभिः अस्माभिः सर्वैः तत् चिन्तनीयं भवति। अतः एतत् तदर्थम् अस्माभिः एतादृश तत्र कार्यशाला या च इदानीम् आयोजिता वर्तते, एतादृशी कार्यशाला अस्माभिः सर्वथा द्रष्टव्या भवति। एतादृश कार्यशालायाम् अस्माकं भागग्रहणं स्यात्। असकृत् भागग्रहणं भवति चेत् बहून् च विषयान् वयं ज्ञातुं शक्नुमः एवं अनुसंधान संदर्भे बहून् तावत् सन्देहान् अपि दूरीकर्तुं शक्नुमः। अतः सर्वथा अपि अस्माभिः उच्यते कक्षायां टू नो द मिनिमम मेथडोलॉजी, रिसर्च मेथडोलॉजी। वस्तुतः एतदर्थम् अत्यन्तम् अभिनन्दनीयाः भवन्ति शिक्षा केन्द्रस्य निदेशकाः एवं कार्यशालायाः अस्याः समायोजकाः एवं तेषां गणस्य महता श्रमेण महता परिश्रमेण एषा कार्यशाला सम्पन्ना वर्तते। एतादृशी कार्यशाला असकृत् कुलपति महाभागानाम् अनुग्रहेण अनुकम्पया च तादृशी कार्यशाला सर्वथा भवेत्, येन अस्माकं छात्राणां समेषाम् अनुसन्धानपद्धतौ नैपुण्यं सम्पादयितुं विभागः शिक्षा विभागायं तावत् सफलः भविष्यति। अतः अस्मिन् सन्दर्भे उपस्थितान् सर्वान् ज्येष्ठान् प्रणिपत्य एवं छात्रान् सर्वान् मदीयाः शुभकामनाः वितीर्य विरमामि। सर्वेभ्यः नमस्कारः। आशीर्वचो भी वयं धन्याः। आचार्येभ्यः धन्यवादः। अस्यां कार्यशालायां छात्रकल्याण संकाय प्रमुखाः आगतवन्तः। तेषां तेभ्यः अपि सुस्वागतम्। अन्ये ये अध्यापकाः आगतवन्तः तेभ्यः अपि स्वागतं सुस्वागतम्। अधुना विशिष्टा अतिथयः NKT नेशनल कॉलेज ऑफ एजुकेशन फॉर वुमेन चेन्नईतः आगताः प्रोफेसर N कलाई RC महोदयाः अनुरुन्धे स्वीय आशीर्वचोभिः अस्मान् उद्बोधयन्तु। Yeah, Saraswati Devi is another name. Namaskaram everyone. I am very happy to be here. I am hailing from Parsadi Bhumi to Venkateshwara Bhumi. Okay, this is a blessing which I got through our Vice Chancellor. I would like to extend my sincere and heartfelt gratitude to the Honorable Vice Chancellor and Professor Venkatrao sir and Professor Sanjay Shekhar sir for inviting me to be the resource person at this great workshop. I could witness the kind of energy, the bubbling energy, and the focus, the momentum with its participants. Really, I became a little younger. Okay, at this age. After witnessing your participation here, I feel a little younger. I'm really worried. Why did I retire? I very recently retired from my service. I feel, why did I retire? So it gives me so pleasure here. And research is nothing but seeing what others have seen, but thinking in the way which others have not done. That is mere research. Okay? So this workshop would have ignited you to get the skills, to empower you with the skills and of research and doing analysis using appropriate statistical tools. So at this juncture, I would like to say, when you conduct a research,
They say research is not everybody's cup of tea, but today it is everybody's cup of tea, provided you take the correct, as our chief guests were rightly pointing out, you take the correct, appropriate tool to conduct your research very effectively. Nowadays, doing research is very easy, but doing a worthwhile research is difficult. I wish everyone to do worthwhile researches. So with the advance of this, even any National Education Policy 2020 is advocating multidisciplinary approach in education. So let us open our mind. We have to do multidisciplinary researches. I wish these participants, the eminent professors, the professors, and the scholars, okay, the enthusiastic scholars to take up multidisciplinary researches, come out of here, be open-minded, okay, take up the, you can take up fundings. The government is ready to give fundings. I wish you to take up researches, taking funding from the funding agency. And one more thing, don't stop your research with your PhD. PhD, my guide used to say, PhD is only your beginning. Okay, don't stop with the research of PhD. To try to expand. Now I say, as Vivekananda says, arise, awake, stop not till the goal. You have been aroused at correct time, right time. This workshop has awakened your research momentum. Carry on the momentum, maintain it. No goal is there for you. Don't fix up your goal. Okay, you keep on progressing and publish your research. Your research findings should not be stocked in the library in the form of research. It should be disseminated to the society and also to the nation at large and help the society, the nation to prosper. Humble. With this, I wish everyone to be a good researcher, emerge, be a very efficient researcher. All the best. महोदयाः सम्यक्तया अस्मान् उद्बोधितवत्यः महोदयाभ्यः धन्यवादान् व्याहरामि। इदानीं सारस्वत अतिथयः अस्माकं कुलसचिव महोदयाः सङ्गणकशास्त्रे निष्णाताः अस्माकं पोषकाः आचार्याः प्रोफेसर रमाश्री महोदयाः अनुरुन्धे प्रिय आशीर्वचोभिः अस्मान् अनुगृह्णन्तु। Respected Vice Chancellor and dignitaries on the and off the dais and participants of the workshop and my dear colleagues. Good morning to you all. Let me first congratulate all the participants of the 2-week workshop on research methodology, and I hope this really went on well and you got benefited by this. And next, I congratulate Professor Venkatrao and his team for successfully conduction of a 2-week national workshop on research methodology. Thank you, sir. On behalf of the research scholars of the university, I thank you. And every university is identified or ranked by the academic programs and research, but research is given nowadays a very top priority, and research university ranking is based on the research only. So what is the how do you qualitatively measure the research efficiency of a university? By the way of the papers, books produced by the staff and students. As pointed out by the chief guest of this workshop, your suggestion is well taken, and on behalf of our and it will be definitely conveyed to the IQAC director and heads of the institutes, and on behalf of the vice chancellor, I am sure that those students who write papers in qualified journals will be given financial assistance if required, as you suggested. And from Venkatrao sir, I hear that actually every research has different stages of if a student just gets admission into the research, the various, it's like a journey area, research area, problem fixation, literature survey, research methodology, and the way and skill. Once the problem is
fixed, you have to do it in a qualitative way. For that, you can do with the qualities that you have already have, but you always have to acquire better skills, as told by our past colleague and the registrar of the Vedic University. Definitely. And I am sure that the data that you are working on research is not in line with the other research institutions of the other universities. You will be working with the text, so you must need text processing skills. For that, I think one separate workshop for 1 week may be required. And see, as suggested by the chief guest, you have to do with the technology. You have to be in line with the technology, to be in pace with the other modern subject, other students of the world. So you have to use technology, but you should not deviate from your research area. But for that, in order to sharpen your qualitative research, you must be using technological skills, and you should learn how to process text and how other students are doing research when the data is of the same thing, and how to link up your research outcomes with the contemporary challenges. These are all the things that you have to ponder over. As rightly said by the Kalai Arasi madam, you have to should not stop with the acquisition of award of the PhD degree, and you have to go on with the you have to still pursue the research work in your either career or in your job area. And I finally thank all the organizers of this national seminar for giving me such a nice opportunity to be with you on both the inaugural and valedictory sessions. I thank you one and all. Thank you. महोदयः सम्यक्तया अस्मान् अनुगृहीतवत्यः। महोदयाभ्यः धन्यवादान् वितनोमि। साम्प्रतम् अनुरुन्धे शिक्षाशङ्काय प्रमुखः मातृकल्पः छात्रवत्सल्यः आचार्य प्रोफेसर् लता महाभागः प्रिय आशीर्वचोभिः अस्मान् आशीर्वादं कुर्वन्तु। Good morning to you. Really raise two distinct experts, one from Kanchipuram and another from Tamil Nadu. Really, I was astonished. Kalai Arasi madam got a retirement, but I can't believe she looks so young. So education is a continuous process. Madam told that to pursue research and through our life. Okay. So education is a non-stop, just like. So pursuing research should also be continued. Madam, take into our consideration and we follow your advice also. And Venkataramanan sir, also we are very much delighted with your speech about pursuing PhD or to publish a book. Commit to the technological support, which is the best way of today's knowledge development. Sure sir, we follow it. So I am a dean of the department. I participated also, and as a participant also, I want to submit my thoughts. What all these days, this 2-week national workshop on this program, Education Research Methodology program, went on well. How it went on well, I want to submit before you. Sir, though the field is in Sanskrit medium,
to pursue the research. Almost all the program experts who demonstrated their given topics in English medium. I observed as a dean that our research scholars, MEd students, were quite able to understand the language well and responded well, and I felt very happy. The roles were best performed by all the assistant professors, research scholars, and students of our department, so the program has become successful and meaningful. I thank one and all the experts who with much zeal represented their role. Thank you all for giving me this opportunity, just because I expressed my view in English language, just because, and each one of the scholar or assistant professors from different parts of our country, though our own previous students, well responded well about all these days, this program. Thank you. मातृकल्प्याभ्य महोदयाभ्य धन्यवादः। अधुना अस्या कार्यशालायाः भागं गृहीतवन्तः सर्वान् प्रतिभागिनः अनुरुन्धे स्वीयान् अभिमतान् प्रकटयन्तु। अध्यापकेषु कोऽपि आगच्छन्तु। यस्या भवद्भक्तजनार्तिहन्तुः पितृत्वमन्येषु विचारितूर्णं स्तम्भेऽवतारः तमनन्यलभ्यं लक्ष्मीनृसिंहं शरणं प्रपद्ये। नमः सदसे, नमः सदसः पतये, नमः सखीनाम्। संस्कृतभाषा मम मातृवत् अस्ति, मातृभाषा एव। मातृभाषा नास्ति चेदपि यथा कृष्णः यशोदां माता स्वीकृतवान्, अहं संस्कृतं माता इव स्वीकृतवान् अस्मि। अतः किन्तु अत्र बहवः विद्वांसः सन्ति, अतः आङ्ग्लभाषया अपि वाक्यद्वयं वक्तुम् इच्छामि। अस्यां कार्यशालायां वयं we just did a hawk view, सिंहावलोकनम् इति संस्कृते वदामः। Research, every time we do research, for every small thing, when we go to a shop, what we need to buy, we do research with the color, the texture, with the quality. Everywhere we do research, but not statistically. When we do it statistically, there it comes the result perfectly, what we say significance in statistics. Significantly we accept it, it is acceptable or not, that we won't do. But in our life we are doing research continuously everywhere, for marriage, on everything. And I want to say, when our Venkataramanan sir, when he was saying about the education technology, we need the technology. I just want to recall when our Prabhu Shankar sir was explaining, he told many websites. Nobody told that we need many websites to. One example I can give, some websites that GraphPad, socialstats.com, Wasserstats, SoftStats, Minitab, such for the simple statistics. For the advanced software, QSB and or Amor, such websites were explained by sir, but not deeply. But he told that if we need any more detail in this, he is always ready to explain in this. He has given the phone number also. But here, by hand, if we do the statistics, it will be more helpful for us when we do. And of course, I will be very much thankful to all our teachers, gurus, and all our friends. I was very happy, and this conducted very much. All the participants were respected equally. They were given good food, place, and we were enjoyed like a student. We enjoyed these 10 days happily. And of course, the knowledge, it was very high.
we were it was very fast. This we were noting down, and we forgot many points to note down. So here I'll be very thankful that if we are provided that notes and everything, we'll go through it. We'll do some more researches in this, and we'll come up and we'll make our NSU's name bright. Thank you so much. अनिपश्चात् महोदयेभ्यः धन्यवादः। श्रीगुरुभ्यो नमः। सभा सरस्वत्यै नमः। सभाकल्पतरुं वन्दे वेदशाखोपजीवितं शास्त्रपुष्पसमायुक्तं तद्भ्रमरशोभितम् अधिमञ्चं विराजमानान् सर्वान् विदुषः वावन्दित्वा उपमञ्चं विराजमानान् गुरून् ज्येष्ठान् तद्वरेण्यान् स्वशास्त्रतल्लजान् सर्वानपि प्रणिपत्य छात्रान् अभिनन्द्य मत्कर्मणि प्रविशामि। हे भो मान्याः, तत्र भवन्तः जानन्ति एव, आभारते एवमपि वक्तुं शक्यते, विश्वे एव 18 संस्कृतविश्वविद्यालयाः विद्यन्ते। तेषु 18 संस्कृतविश्वविद्यालयेषु अन्यतमः अयं विश्वविद्यालयः, यत्र अस्य विश्वविद्यालयस्य एव छात्राः सर्वत्र सन्ति, सर्वत्र व्यापृताः सन्ति। अहम् एवं वक्तुं शक्नोमि यत् अयं विश्वविद्यालयः अस्माकं मातृविश्वविद्यालयः। तिरुपतिविद्यापीठम् इति नामस्मरणेनैव अस्माकं रोमाञ्चनं भवति। तन्न जाने, यथा वयं मातृगृहं गच्छामः उत मातृ अङ्के उपविशामः, किञ्चित् भिन्नां भावनां प्राप्नुमः। तथैव अस्य विश्वविद्यालयस्य नामश्रवणेन, अस्य विश्वविद्यालयस्य प्रवेशनेन तथा भावना मयि जागर्ति। तत्र अहमेकं वाक्यं वक्तुं इच्छामि। तत्तावत् कार्यशालायाः अस्याः यदा अहं सूचनां श्रुतवान्, तत्तावत् अस्मिन्नेव समये मार्च 6 and 7 अस्माकं सेण्ट्रल् संस्कृत यूनिवर्सिटी गुरुवायूर् परिसरे एव राष्ट्रीया संगोष्ठी समायोजनीया इति कल्पना अस्माकम् आसीत्। तर्हि यदा आचार्याः अत्र शिक्षाकेन्द्रस्य निदेशकाः अस्माकं गुरवः प्रोफेसर् आर् वेङ्कटराव् महोदयाः अहं सूचितः, अरे अत्र अस्माकं तिरुपतिविद्यापीठे कार्यशाला प्रचलति, भवान् अत्र आगच्छति, तत् पोस्ट्पोन् करोतु इति। तथैव मम गुरवः विद्यन्ते, साक्षात् पितृकल्पाः आचार्याः आर् चन्द्रशेखरवर्याः, तेपि माम् असूचयन्, भवान् अत्र आगच्छतु, तत्कार्यम् अनन्तरमिति। एवं ज्येष्ठैः अहम् आदिष्टः अस्मि, तत्तावत् विद्यापीठस्य कार्यम् आदौ प्रधानं मुख्यमिति। यद्यपि लैव् प्रचलति, अहं CSU कर्मकरः अस्मि चेदपि मातृसंस्थायाः विषये किञ्चित् यदा वदामः चेत् रोमाञ्चनम् आगच्छति। ज्येष्ठानां गुरूणां पुरतः इदानीं कण्ठः अग्रे न गच्छति चेदपि इदं वाक्यं स्वतः बॉटम ऑफ मै हार्ट आगच्छति इति वक्तुम् इष्टवान्। अतः अहं तत्र कन्वीनर् अस्मि नेशनल सेमिनार् मध्ये, तदपि पोस्ट्पोन् कृत्वा कार्यशालायाम् अस्यां भागम् ओढव्यमिति धिया अत्र आगतवान् अस्मि। अतः आदौ अत्र एकेपि ज्येष्ठाः विद्यन्ते, शिक्षा परिषदः उत संस्थायाः अध्यक्षाः प्रोफेसर् वेङ्कटराव् महोदयेभ्यः धन्यवादान् वितनोमि, मह्यम् एनम् अवसरं कल्पितवन्तः इत्यतः। तथैव मम अनुभवं यदि वक्तुम् ईहे, अहं तावत् 27 अहं गृहात् गुरुवायूर् प्राप्तवान् अस्मि। 28 प्रस्थाय पुनः 29 तत्र आगतवान्। फुल् आफ् पैक्ड वर्क् इति वक्तुं शक्यते। अत्रैव स्थित्वा सेमिनार् विषयेपि कार्यम् अकरवम्। तर्हि कार्यशालायाः विषये वयं वदामश्चेत्, वस्तुतः अत्र CSU सेण्ट्रल् संस्कृत यूनिवर्सिटी मध्ये 12 परिसराः विद्यन्ते। प्रत्येकं परिसरात् अपि इमे आचार्याः द्वयोः स्थानं कल्पितवन्तः। मार्च् मासः अस्ति, सर्वत्रापि कार्यव्यस्तता भवति। भवन्तः समेपि जानन्ति एव, मार्च् 7 प्रगतदिने अस्माकं कान्वकेशन् अभूत् इति। तर्हि तत्र अन्ये समेपि शिक्षकाः व्यस्ताः इत्यतः अन्ये आगन्तुम् अशक्ताः। तर्हि तदर्थमपि क्षन्तव्योऽयं जनः, अस्माकं विश्वविद्यालयात् अन्येपि जनाः नागतवन्तः। नो चेत् विद्यापीठम् इति नामश्रवणेनैव सर्वेपि धावनं कृत्वा आगच्छन्ति। तथैव 10 दिनेषु अत्र अस्माभिः किं वा प्राप्तम् इत्युक्तौ,
वस्तुतः विद्यापीठे विद्यमानानां ज्येष्ठानां गुरूणां नामस्मरणं स्वतः क्रियते अस्माभिः। तत्र अस्माकं गुरवः इमे वर्तन्ते, तादृशाः ज्येष्ठाः आचार्याः प्रातस्मरणीयाः प्रोफेसर् मुरलीधरशर्माणः अस्य विश्वविद्यालयस्य प्राक्कुलपतयः आसन्। तथैव अस्माकं मीनन् महोदयाः, मम साक्षात् गुरवः प्रोफेसर् हैमोतिशं महोदयाः, एवं चन्द्रशेखरवर्याः, वेङ्कटराव महोदयाः, अन्ये समेपि ज्येष्ठाः इति। तथैव दशसु दिनेषु अत्र एकेपि रिसोर्स् पर्सन् रूपेण समागताः विद्यन्ते, सर्वेषां नामानि मुखे एव विद्यन्ते। तत्रापि मम अनुभवं वदामि, प्रायतः समेपि एवमेव अनुभूतवन्तः स्युः। प्रोफेसर् KNVS मूर्तिमहोदयाः, लिटरली हि राक्ड् द सेशन्स्। वस्तुतः तस्मिन् समये तेषु सत्रेषु अस्माभिः आसन्दे न उपविष्टमासीत्, किञ्चित् उड्डीयमानमासीत्, तथा तस्य सेशन् आसीत्। तथैव एट् द एज् आफ् 72 इयर्स् प्रोफेसर् निर्मल ज्योति महाभागा अत्यन्तं रव्यं दिव्यं भव्यं सा पाठितवती। तर्हि ग्रास् रूट् मध्ये गत्वा, ग्रौण्ड् रूट् मध्ये गत्वा कथं चिन्तनीयम् अस्ति, कथम् अस्माभिः स्टाटिस्टिकल्ली कर्तव्यं वर्तते इत्यादिकं सर्वं बहु सम्यक् पाठितवती। एवमेव शारदा महोदयाः, यशोदा महोदयाः, वन् मोर् राक् पर्सनालिटी तावत् डाक्टर् लावण्या कुमारी महोदया, she was tremendous, extraordinary, fabulous इति वक्तुं शक्यते। स्टाटिस्टिक्स् पाठितवती, समयाभावात् अतिशीघ्रं पाठितवती इति तस्यै इतोपि सत्रान् अकल्पयन् उत समयः आदात् सा इतोपि सम्यक् पाठयितुं शक्नोति इति मम भावना आसीत्। तर्हि CSU पक्षतः वयं 8 जनाः अत्र स्मः। समेषां शिक्षकाणाम् अयमेव भावः वर्तते, इयमेव भावना वर्तते तावत् सापि अत्यन्तं रम्यं दिव्यं भव्यं पाठितवती। एवं वदामश्चेत् समेपि शिक्षकाः सम्यक् पाठितवन्तः। अन्ततो गत्वा अत्रैव सभायां विद्यन्ते प्रोफेसर् रिटैर्ड् कळै अरसि महाभागः। शी वास् आल्सो टाट् वेरी वेल् लैक् ए मदर्। यथा अहम् उक्तवान् अस्मि, इदानीं मातृसंस्थाम् आगच्छामः, मातरमेव अस्माभिः प्राप्तं वर्तते, तर्हि तथा ताः अपि अस्मान् पाठितवत्यः। एवं प्रत्येकं सत्रे विशिष्टं ज्ञानं प्राप्तवन्तः। अहं 2008 मध्ये रिसर्च् मध्ये registration कृतवान्। 2012 I completed my research in the guidance of respected renowned personality is the backbone of this Vidyapitha. I proudly say that wherever I go, I worked at Jammu and I have visited several campuses of Central Sanskrit University. Now I am at Guruvayur campus from 10 years onwards. He is my guide, he is my philosopher, he is my everything, like my father, Professor R. Chandrasekhar sir. 2012 मध्ये अहम् उपाधिं स्वीकृत्य संस्थाने प्रविष्टवान्। ततः प्रभृति एतत् क्षणं यावत् अत्र अहं स्थित्वा वाक्यद्वयं वदामि उत किञ्चित् भोजनं करोमि, तत्र कारणभूताः इमे एव आचार्याः, मम पितृकल्पाः। तर्हि एते सर्वे सम्यक् कार्यं कृतवन्तः, एते सर्वे अत्यन्तम् उत्तमतया अस्माकं कृते मार्गदर्शनं दत्तवन्तः। अहम् अद्य एषु 10 दिनेषु पुनः एकवारं शिक्षां प्राप्तवान्। अस्मिन् वयसि अपि अत्रैव प्रायतः ऑन एन एवरेज वेङ्कटराव महोदयाः तत्र सूचितवन्तः रिपोर्ट् पठनसमये 40 सेशन्स् आसन्। ऑन एन एवरेज 60 सब्जेक्ट्स् वर टच्ड और कंप्लीटेड और कवर्ड। तर्हि 40 सेशन्स् मध्ये वेङ्कटराव महोदयाः अपि अत्रैव आसन्, चन्द्रशेखर महोदयाः अपि अत्रैव आसन्। मध्ये मध्ये कदाचित् अहं विलम्बेन आगतवान् स्यां, परन्तु इमे आचार्याः समये we got a bit of scold. Some what you call resource person also scold us. Professor Kadiravan sir, he said that if I take a class, that every participant should be there on the time by 9 o'clock. This is not my institution, that's why I am not saying anything to that. Our Vaishnav madam also experienced that. तर्हि एवं सोऽपि महोदयः अत्यन्तं सम्यक् पाठितवान् आसीत्। एवं समेपि अत्र रिसोर्स् पर्सन्स् ये विद्यन्ते सम्यक् पाठितवन्तः। एवमेव वेङ्कटराव महोदयाः एवं कुलपति महोदयेभ्यः च अहं धन्यवादान् वितनोमि। आवासव्यवस्था, भोजनव्यवस्था, भवतां हास्पिटालिटी, तथैव अत्र ये सहसंयोजकाः 5 जनाः 5 पाण्डवाः इति प्रथमे दिने अत्र सूचनाम् अकार्षुः। तथैव अस्माकं आलोक महोदयः, जयंत नुनिया महोदय, the one who has lot of what you call inherent capacity to do such activities. He was running and running here and there. So the one who did all these technical works. एवमेव अस्माकं लक्ष्मण महोदयाः,
भोजनव्यवस्थायाम् एवं समेऽपि जनाः अत्र एकेपि पञ्च सहसंयोजकाः विद्यन्ते आदन्ना महोदयः he was only no Telugu that what I heard that but he was such a good at English he is such a good at English एवमेव सर्वेपि सहसंयोजकाः एवम् अन्येपि शिक्षकाः अस्माकं मित्रमणयः सीताराम महोदयः एवं दत्तु एवमेव माधवराव महोदयः शेखररेड्डिवर्याः अन्ये समेपि अत्र ये विद्यन्ते मुख्यतया अस्माकं विद्यापीठं वयम् आगच्छामः ज्येष्ठानां गुरूणाम् आचार्याणां दर्शनं कुर्मः इति एवमेव अन्येषां स्मरणं भवति इति अत्र अहम् एकम् अनुभवम् उक्त्वा विस्तरात् विरमामि मम रिसर्च् मध्ये स्टाटिस्टिक्स् मध्ये मार्गदर्शनं मां मह्यं दत्तवन्तः आचार्याः साम्प्रतं वैदिकविश्वविद्यालयस्य रिजिस्ट्रार् महोदयाः विद्यन्ते प्रातस्मरणीयाः मार्गदर्शकाः आचार्याः त्रिपाठी महोदयाः तेभ्यः अहं विशेषधन्यवादान् वितनोमि एवमेव अत्र रिसर्च् स्कालर्स् अपि वण्डर्फुल् विद्यन्ते अहम् इदानीं CSU गुरुवायूर् क्याम्पस् मध्ये कोर्स् वर्क् मध्ये पाठितवान् आसम् तत्र यद्यपि नैके अंशाः अस्पष्टाः आसन् प्लागरिसम् विषये अन्येषु विषयेषु एथिक्स् आफ् द रिसर्च् इत्यादिषु विषयेषु पाठनम् अकार्षमहं यदपि नैके अंशाः अस्पष्टाः कार्यशालायाम् अस्यां भागं स्वीकृत्य नैकेषु विषयेषु स्पष्टं ज्ञानं प्राप्तवान् अत्र रिसर्च् स्कालर्स् अपि अत्यन्त उत्तमाः सन्ति न कोऽपि छात्रः तादृशम् एकं वा वाक्यं नेगेटिव्लि वा उत कामेण्ट् रूपेण वा न उक्तवान् आसीत् तेषां व्यवहारः अत्यन्तम् उत्तमः आसीत् अतः एनं सुष्ठु उत्तमम् अवसरं ज्ञानं प्राप्तुं कल्पितवद्भ्यः आचार्येभ्यः प्रोफेसर् आर् वेङ्कटराव महोदयेभ्यः तथैव चन्द्रशेखर महोदयेभ्यः एवं समेभ्यः अहं गुरुवायूर् परिसरपक्षतः धन्यवादान् वितनोमि जयतु भारतं जयतु संस्कृतं जयतु जय गुरुवायूरप्पन् धन्यवादः डॉक्टर विद्याधर प्रबलः महोदयेभ्यः हार्द्यं धन्यवादः कोऽपि नमस्सभाये सभापतिभ्यश्च मरी कबरी भार भ्रमरी मुखरी दूरी करोतु दूरितं गौरी चरण पंकजम अनुभव कथनम कठिनता अनुभूयते यदा रसगोलकं भुक्त्वा आगतवन्तः तर्हि कोऽपि पृच्छति यद् मधुरं तर्हि वक्तुं न तावत् मधुरता अत्र अनुभूता शिक्षणे वा भोजने वा आवासे वा पुनः विषयाणां चयन अंशे विषयाणां चयनं निदेशकेभ्यः संयोजकेभ्यः कृतवन्तः उत्तम विषयाणां चयनम् एतैः कृतं तदनु ये संसाधकाः रिसोर्स् पर्सन् समागत्य अस्मान् सम्यक् रीत्या उद्बोधितवन्तः शैक्षिक अनुसंधान विषये विमर्शः द्विसाप्ताहिकी कार्यशाला आसीत् परन्तु मे मनसि एवम् आगतम् अत्र शैक्षिक अनुसंधान सांख्यिकीय विधि विषयक विमर्शः अत्यधिक अभूत् पुरातनकाले यदि शोधकार्यं कुर्मः चेत् तत्र चतुर्थ अध्याये दत्तांश संकलनं कृत्वा विश्लेषणं कुर्मः तर्हि तदानीं सांख्यिकीय विश्लेषणे मीन् मॉड अथवा टी टेस्ट पर्यन्तं गच्छामः परन्तु अत्र संसाधकाः अन्य क्षेत्रे अपि प्रवेशः कारितम् एनोवा अथवा जेड टेस्ट इत्यादि अनेक विधीनां विमर्शः अत्र अभूत् विशिष्य शोधकार्यरताः छात्राः तेषां कृते अध्यापकानां कृते अपि उपकारकत्वं भजते यतोहि अत्र पुरातनकाले यदि शोधकार्यं कुर्मः चेत् सांख्यिकीय विश्लेषणं करणीयं चेत् दत्तांश संकलनं कृत्वा तदनु मार्गदर्शनं कर्ते अथवा काठिन्यम् अनुभूयते तदानीं किं भवति यः सांख्यिकीय विषय विशेषज्ञः अस्ति तस्य सविधे गत्वा धनं दत्वा शोधकार्यस्य विश्लेषणं कारणीयं परन्तु अधुना प्रायः न दरीदृश्यते शैक्षिक अनुसंधान विधि विमर्श विषये कार्यशाला स्थापितं परन्तु अस्य औट्कम् इति पश्यामः चेत् सर्वे हि सांख्यिकी विधि विश्लेषणे निपुणाः
अब हम अन्ते मद करते अवसर प्रदत्तेभ्यः समेषां करते धन्यवाद वितर्य विरमामि विस्तरात्। महोदयानां धन्यवादः। कोऽपि छात्रः आगच्छति। Good afternoon, my professor, scholars, my dear friends. कुछ मेरा जो फीलिंग है वो शेयर करना चाहती हूँ। इधर आके बहुत कुछ मैंने सीखा, लाइक हाउ टू फॉर्मुलेट the research problems, review of related literature. रिव्यू ऑफ रिलेटेड लिटरेचर में बहुत कुछ मैम ने बताई थी, शारदा मैम बताई थी। वो लिटरेचर में हम लोग कैसे वो रिव्यू कैसे ढूंढ पाएंगे, तो जो सर्च इंजिन्स है उनके बारे में, और साइटेशन कैसे हम लोग जनरेट कर सकेंगे। वो साइटेशन ये सर से मेरा अपील है, वो साइटेशन जनरेट हम लोग तो सभी लोग नहीं कर पाते, मतलब जानते हैं ये जोटेरो, मेंडले, एंड नोट, तो ये ये कैसे इलेक्ट्रॉनिकली हम लोग कैसे जनरेट कर सके, हैंड्स ऑन एक्सपीरियंस ये होगा तो बहुत अच्छा होगा। और नेक्स्ट टाइम कुछ हम लोग कुछ इस तरह कुछ वर्कशॉप होंगे तो मैं ज़रूर आना चाहती हूँ। और ख़ास करके इधर मैंने सीखा, मुझे फील ही नहीं हुआ मैं अलग एक यूनिवर्सिटी से इधर आई हूँ, ये तो मेरे लिए नया है। लेकिन इधर का जो सब प्रोफेसर्स है बहुत हम्बल एंड बहुत डाउन डाउन टू अर्थ, मुझे ये बहुत अच्छा लगा पर्सनली। और वेंकटराव सर तो कुछ कुछ सेशन में एंड में बता रहे थे रीइंफोर्समेंट, पॉजिटिव रीइंफोर्समेंट, ये क्वेश्चनिंग करो नहीं तो नहीं सीख पाओगे, क्वेश्चनिंग करना है। ये मुझे बहुत अच्छा लगा, क्योंकि एक टीचर में ये होना चाहिए स्टूडेंट को इनकरेज करना, पॉजिटिव रीइंफोर्समेंट। तो बहुत कुछ सीखा। और लाइक ये जो 2 वीक नेशनल वर्कशॉप, ये तो मैंने रिसर्च मेथोडोलॉजी ओरिएंटेड बहुत कुछ मैं लेकर जा रही हूँ नॉलेज। इनके साथ साथ कैसे एक प्रोफेसर का जो बिहेवियर कैसे होते हैं, कितना हम्बल होते हैं, वो भी सीखना ज़रूरी है। नहीं तो टीचर स्टूडेंट जो कम्युनिकेशन ये गैप ही रह जाएंगे। ये जब मीटेंगे तभी स्टूडेंट कुछ बोल पाएंगे। तो मेरा जो टॉपिक ओरिएंटेड जो प्रॉब्लम है, तो इधर आकर सर ने बताए, चंद्रशेखर सर ने बताए, हाँ वो योगा ओरिएंटेड, ठीक है उधर जाओ, जाकर टीचर से बातें करो। ये मुझे बहुत अच्छा लगा। और बसनेमी मैम तो खास करके मेरा जो प्रॉब्लम जो स्टैटिस्टिकली जो भी, और मेरा पर्सनालिटी कुछ टेस्ट है सीवीटी लाइक वगैरह, मैम ने मुझे बहुत हेल्प किया, बहुत बहुत थैंक यू सो मच। मुझे बहुत अच्छा लगे इधर रख के, थैंक यू। धन्यवादः। Honorable VC sir, Professor GSR Krishnamurthy sir, and other dignitaries on the dais and of the dais. Actually, I am very thankful for giving me this opportunity to address something about this program. When I was at Jammu and I had another plan, and suddenly I received the call from Director Sir Professor Venkat Rao, and suddenly I cancelled my program and agreed to come Tirupati and
want to join or participate to this program. On the second days, I told actually if we keenly focus some thesis, we can find there are lot. These theses are severely affected with the misconception. This is because of insufficient knowledge only. And today we got lot of information, knowledge from several greatest resource persons, and really this program was so wonderful, so informative, so effective. Definitely it will help us for further teacher. Thank you very much. Thank you so much. धन्यवादः शिवाशिष पागल महोदयेभ्यः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां ससभापतिं वन्दे सभामिमाम्। महदिदं प्रमोदस्थानं यत् राष्ट्रीयसंस्कृतविश्वविद्यालयस्य पक्षतः सेवारतशिक्षकशिक्षाकेन्द्रम् इत्यनेन शैक्षिकानुसन्धानविषये राष्ट्रीयकार्यशालेयम् आयोजिता। यतः सर्वदा अस्माभिः अवलोकितं यत् विभागाः सन्ति एव अत्र, सर्वेपि कार्यशालाः आयोजयन्तः आसन्। वयं शोधच्छात्राः सर्वदा चिन्तयामः स्म अस्माकं विभागस्य पक्षतः शोधविषये कदा आरप्स्यते इति अस्माकं तत्र चिन्तितमासीत्। तर्हि तेन नाम बहु अपेक्षाः विषयाः अस्माकं कृते सकाले अनया कार्यशालया दत्तमस्ति। एवं च शैक्षिक अनुसन्धानविषयः एकः तादृशः विषयः, यद्यपि वयं पठन्तः पाठमपि तत्र अनवरत अध्ययनेन अभ्यासेन एव विषयस्य स्पष्टता भवति। तत्रापि सांख्यिकी या अस्ति, सांख्यिकी जामिताम् उत्पादयति कदाचित्, यतः वयं समीचीनतया ज्ञातुं न प्रभवामः। तर्हि तादृश अंशेषु शोधछात्राणां अतीव तत्र विषयस्य एतद् भवेदेव। तदर्थं कार्यशालायां के अंशाः भवेयुः, शोधछात्रैः अस्माभिः कीदृशाः अंशाः ज्ञातव्याः, शोधं कार्यं कर्तुम् अत्यन्तम् अपेक्षिताः अंशाः के इति समीचीनतया योजनां कृत्वा अत्र कार्यशालायाः समिति अस्माकम् आचार्यजनाः सन्ति, तेषां सर्वेषां कृते अतीव धन्यवादाः। तर्हि शोध अंशाः ये आवश्यकाः तदनु एव सम्पूर्णभारतदेशे ये सन्ति विशेषज्ञाः तेषां चयनम् एवं च तेषाम् अत्र आनयनं, कदाचित् सांख्यिकी विषयः यः भवति जामिताम् उत्पादयति, परन्तु अत्र ये प्रभुचरण महोदयः वा कदिरवन् महोदयः एवं च अरसि महोदय तादृशाः बहवः आगतवन्तः, अत्यन्तं प्रभावीरूपेण पाठितवन्तः। एवं च कठिनः विषयः भवति सांख्यिकी विषयः, परन्तु अतीव सारल्येन अत्यन्तं सरलया रीत्या ते पाठितवन्तः। प्रत्येकस्य अध्यापकस्य समीपं गत्वा पाठानन्तरम् अहं फीड्बैक् अपि दत्तवती। बहु वयम् उपकृताः, लाभान्विताः। एवं च यतः वयं तस्मिन् समये स्मः, वयं समस्यां चित्वा समीचीन अनुसन्धानं कर्तुं यद् आवश्यकमस्ति तदत्र उपलब्धमस्ति। अतः वयं बहु उपकृताः। तदर्थम् अत्र या कमिटी वा समिति वा अस्माकम् आचार्याः सन्ति, अस्माकं विभागपक्षतः बहु किमुच्यते कृषिद्वारा कृतमस्ति, तर्हि तस्य अवश्यमेव फलं भविष्यति। यतः एकं श्लोकमहं स्मरामि, न विद्यते यद्यपि पूर्ववासना। अस्माकं पूर्ववासना सांख्यिक्यां वा शोधविषये वा नास्ति, इतः आरभ्य भविष्यति एव। न विद्यते यद्यपि पूर्ववासना गुणानुबन्धी प्रतिभानमद्भुतं श्रुतेन यत्नेन च वागुपासिता
ध्रुवं करोत्येव कमप्यनुग्रहं अतः श्रुतं नाम अस्माभिः श्रोतव्यमादौ ज्ञातव्यं चेत् श्रवणसंस्कारः सांख्यिक्याः विषये शोधविषये च अत्र आरब्धः अतीव अभ्यासपूर्वकं महोदय उक्तवान् आसीत् एतावत् कालं पर्यन्तम् अत्र उपविश्य पठितुं किञ्चित् अभ्यासः अपेक्षते तादृशः संस्कारः श्रवणसंस्कारः अत्र आरब्धः अस्ति अतः वयम् अग्रे गत्वा कर्तुं शक्नुमः अस्माकम् आचार्याः भवन्ति सर्वदा आदर्शपूर्णाः यतः अस्माभिः कदाचित् समयेन अत्र अनुपस्थिताः आस्म परन्तु प्रतिदिनं सार्धनववादने आचार्याः उपस्थिताः भवन्ति तर्हि अस्माकम् आदर्शपूर्णाः सन्ति अस्माकम् अध्यापकाः एतत् सर्वम् आहत्य अहं हार्दं कार्तज्ञं विनिवेद्य विरमामि धन्यवादाः धन्यवादः विद्यासुधा। अधुना अस्याः सभायाः सभापतयः प्रातः स्मरणीयाः साहित्यशास्त्रे निष्णाताः पयोषापयोविवेचकाः आधुनिककालिदासः विद्वांसः प्रशासनकार्येषु कुशलाः नानाशास्त्रे निपुणाः अस्माकं कुलपतयः आचार्य प्रोफेसर GSR कृष्णमूर्ति महोदयान् अनुरुन्धे श्रीय आशीर्वचोभिः अस्मान् अनुगृह्णन्तु इति तं प्रार्थये। धर्मस्य तत्त्वं निहितं गुहायां पूषन्नपावृणो शुक्लयजुर्वेदे ईशावास्योपनिषदि अयं मंत्रः वर्तते। प्रायः समग्र विश्वे ये अद्भुत विषयाः सन्ति ते सर्वे गुप्तरूपेण भवन्ति। तेषाम् उपरि आनयनमेव अस्माकं कर्तव्यं भवति इति ऋषयः चिन्तितवन्तः। पश्यन्तु एकं सलाटुः वर्तते आम्रसलाटु तदेव किञ्चित् कालानन्तरं तत्र रसे स्पर्शे वर्णे रसे एवं गन्धे च पृथक्तया आयाति। कथम् आयाति चिन्तनीयं किल। तदेव किञ्चित् कालानन्तरं तस्य च मृदु यदि कठिनं भवति चेत् मृदु भवति यदि कदाचित् गन्धः नास्ति चेत् गन्धः आयाति रसः यदि आम्लः भवति चेत् मधुरः भवति एवमेव किल। तर्हि कथम् एवं जायते एतादृशाः प्रश्नाः अवश्यम् अस्माकं प्रकृतितः उत्थापनीयाः। अयमेव प्राचीनसमये आसीत्। तदेव कुत्र कथं जायते विजातीय तेजस्संयोगेन पदार्थेषु रूप रस गंध स्पर्शाः चत्वारः नाम परिवर्त्यन्ते। तत् परिवर्तनं केन जायते इदञ्च न्यायशास्त्रे तद् वर्तते। तत्र परिवर्तनं कथम् आरभ्यते परमाणुभ्यः आरभ्यते वा अणुकद्वेणुक ततः आरभ्यते वा कथं जायते। तैः महान् प्रयासः कृतः। स एव प्रयासः पीडुपाकवादः पिठरपाकवादः। बौद्धैरपि अयं विषयः स्वीकृतः। ईदृशानि तत्त्वानि यदि बहिः आनीयन्ते तदानीं नूतन आविष्करणानि भवन्ति। तस्य कृते विलक्षणं किमपि विलक्षणः बुद्धिविशेषः अपेक्षितः। अधुना विद्युत् अस्ति किल। विद्युतः स्रष्टा कः भवति इनोवेटर् कः भवति एडिसन्। तस्य बाल्ये तस्य च मनसि जिज्ञासा जाता अण्डाः भवन्ति किल। यदि कुक्कुटी अण्डस्य उपरि उपविश्य किञ्चित् कालपर्यन्तं तिष्ठति चेत् शिशुः भवति। तर्हि अहम् उपविश्य कतो न भवेयम् इति अण्डं स्वीकृत्य तत्र उपविष्टः सर्वमपि खराब् जातम्। नाम एतादृशं किमपि नूतनं स्वीकृतं तस्य बुद्धिविशेषः अपि भिन्नो भवेत् एवमेव किल। तर्हि तादृशाः प्रश्नाः उद्भावनीयाः। अधुना क्वालिटेटिव् क्वान्टिटेटिव् रिसर्च् भवति। क्वान्टिटेटिव् रिसर्च् सामान्यतया भवति। अधुना किं भवति अधुना अस्मिन् समये बीजेपी पक्षम् एके
तत्र अवलम्बन्ते किञ्चित् एवं सर्वे कुर्मः तत्र स्टाटिस्टिक्स् कुर्मः एवं भवति 80-20 भवति आन्ध्रदेशे 20-80 भवति एवं रूपेण सर्वमपि कृत्वा तदपि रिसर्च् एव भवति क्वाण्टिटेटिव् रिसर्च् क्वालिटेटिव् रिसर्च् अपेक्षितं किल तत्र क्वालिटेटिव् रिसर्च् मध्ये कुत्र there are 4 types of research no historical research descriptive research applied research तदपेक्षितं भवति अस्ति अस्माकं पार्श्वे किं तत् विद्युदस्ति दीपः कथं ज्वलति तस्य कृते तद् अनुप्रयोगः क्रियते चेदेव किल सर्वापि सामग्री वर्तते पाकः कथं करणीयः इति न ज्ञायते पाकस्य अन्वेषणं यः कृतवान् सः महान् सामान्यो नास्ति यतः तत्र कस्यापि कुत्रापि किं क्रियते पोट्लकायि अंटारु कदा पोटलि अनन्तरम् अस्माकम् अण्डः उभयोः मेलनं कृत्वा भुक्त्वा दिवं गतः तदानीम् अस्माकं कृते दर्शितवान् न वा एतत् एवं रूपेण न करणीयम् इति ज्ञायते किल पाकविषये अपि अनेके विषयाः भवन्ति लघु लघु विषयेष्वपि अनेके विषयाः भवन्ति तत् सर्वमपि अस्माभिः ज्ञातव्यं भवति अधुना एतावत्पर्यन्तं सप्ताहद्वये भवद्भिः सम्यक्तया तत्र प्रशिक्षणं प्राप्तम् अनेके विद्वांसः आगताः भवतां बुद्धेः वर्धनं जातं न्यूनातिन्यूनम् उपवेशने भवतां किं भवति अभ्यासो जातः किल किञ्चित् कालानन्तरम् एवमेव एकमासं भवतः अत्रैव उपवेशयामः यदि कदाचित् 5वादनं 6वादनं वा भवति कुत्रापि न उपरि उत्तिष्ठन्ति तदा अभ्यासः जातः तादृश अभ्यासस्य एतादृशम् अवकाशं कृतवन्तः अस्माकं वेङ्कटराव महोदयाः एतन्माध्यमेन तेषां बहु व्यापक कार्यशाला भवति अहं चिन्तितवान् एतत् फैकल्टी डेवलपमेंट प्रोग्राम वा ते कथितवन्तः वयं तत्र 27 भवामः 27 जनाः तान् उपावेश्य कुर्मः फैकल्टी डेवलपमेंट प्रोग्राम तर्हि बैनर् इदं न भवेत् सेंटर फॉर इन सर्विस टीचर एजुकेशन इति न भवेत् तर्हि अन्यत् इतरे आगच्छन्ति तेपि समागताः कति आगच्छन्ति अस्माकं 15 विश्वविद्यालयाः सन्ति तेभ्यः द्वौ आह्वयामः आगताः केचन नाम जम्मूतः अयम् अस्ति मदनसिंहः अयं विद्याधरोपि अस्ति गुरुवायूरतः आशयतुशीतनकम् आगताः एकेन तत् भवति किल न मे द्वितीये बहुत्व सिद्धि सम्पूर्णभारतात् आगताः इदमपि सम्यक् जातम् अनन्तरं च शोधच्छात्राः अपि आनीताः एतत् कोर्स् वर्क् इव जातं ते एवं रूपेण बहुभिः मेलयित्वा इदं कदाचित् कोर्स् वर्क् ट्रैनिङ्ग् भवति अथवा फैकल्टी डेवलपमेंट ट्रैनिङ्ग् भवति अथवा किं भवति इन सर्विस् तद् भवति एवं रूपेण तैः बहु सम्यक् साधितं बहु सम्यक् जातं भवतां प्रतिक्रिया बहु मया अवगतं अहं कदाचित् ईर्ष्यां करोमि भवद्भ्यः यथा दर्वी पाकरसान् इव अहं सुयोजयामि पाचकाः नाम खादन्ति भवन्तः स्वादम् अनुभवन्ति भवन्तः पाक दर्वी इव भवामि किमपि कदाचित् एतन्माध्यमेन अपि शृणोमि किन्तु सर्वथा श्रोतुं न शक्नोमि इति ईर्ष्यां करोमि अधुना अस्तु एतावत्पर्यन्तम् एवं जातम् अनन्तरम् अस्माकं ये तत्र सन्ति तत्र वेङ्कटरमणन् महोदयाः एते वस्तुतः आन्ध्रीयाः तत्र काञ्चीपुरे एते भवन्ति बहु सम्यक्तया तैः एकः प्रस्तावः कृतः वियत्नां मध्ये यदि म्यानुस्क्रिप्ट्स् भवन्ति तेषां चेमु वा चामु स्क्रिप्ट् कथं भवति तेषां विषये तत् कथितम् अधुना मम अभिप्रायः सर्वत्रापि सर्वेषु विभागेषु अहम् अपील् करोमि गतवर्षे अस्माभिः तत्र किं तत् एतावत्पर्यन्तम् अन्तिमं किल वर्क्शाप्स् कार्यशालाः जाताः
तर्हि आगामिनि वर्षे इंटर्नेशनल सेमिनार कुर्मः। यथा एतावत् न नाम आभारत इन सर्विस कैंडिडेट्स् आगताः 7 जातमिति न, वयं वस्तुतः ततः आनयामः। न मे एते कथयन्ति अहं रिसोर्स पर्सन्स् आनयामि। वयं सर्वेपि मिलित्वा कार्यशालां कुर्मः। तदेव क्वांटिटेटिव् नापेक्षितं, क्वालिटेटिव् अपेक्षितं। द्वित्राः पञ्चशः वा ते एव कवयः। एको वा द्वौ वा भवतां, किन्तु कार्यं यः करोति, नाम शतेषु पुत्रेषु एकः पुत्रः गुणी भवति चेद्वरं वयं 4 एव भवामः। तथा कुर्मः। अल्पेनैव समयेन समग्रतया तस्य धारणं कुर्मः। अधुना अस्माकम् आगतः नागय्य किल, मया पृष्टं नागय्य नाम किं? नागः, नागार्यः, नागय्य। तत्र किं भवति? सर्वत्र लवराम् इत्यनेन इदं कुत्र अस्ति न ज्ञायते। प्राकृतप्रकाशे अस्माकं शब्दानां रूपाणि ज्ञातुम् इदमस्ति। सर्वत्र लवरां, सर्वत्रापि ला रा वा एतेषाम् अक्षराणां लोपो जायते। यदा लोपः जायते तस्य पूर्णार्थं द्वित्वं जायते। आर्य, अज्य, अय्य, नागय्य। एतत् सर्वमपि ज्ञातव्यं किल। अस्माकं स्वामिनाथन् महोदयाः अनेकेषां तेलुगुपदानां ते उत्पत्तिं दर्शयित्वा एवं जायते, एवं भवति, एवं भवति इति। अस्माकम् अस्ति किल कलाराणी, कलारस न, उनका जो तस्य किं भवति, तमिळुभाषायां पेरन् इति नाम अस्ति। पेरन् नाम कः भवति? पौत्रः भवति किल। पौत्रः किमर्थम् इत्युक्ते एकं सांस्कृतिकं तत्त्वं दर्शयेत्। ज्ञायते किल। यदि कदाचित् नाम भवेत्, अयं नाम न स्वीकुर्यात् यदि, स पौत्रः कदाचित् नाम ख्यातिं करोति, यदि अनेन नाम सम्यक् अर्जितं पौत्रेण तत् विनाश्यते। उभयमपि चलति किल। अत एव पेरन् नाम कः भवति? पौत्रः। किमर्थम् इत्युक्ते तस्य नाम पौत्राय दीयते इति। एतदत्र सांस्कृतिकं तत्त्वम् अस्ति न वा? एतादृशान् सर्वान् अपि बहुधा ते प्रबोधयन्ति स्म वि स्वामिनाथन् महोदयः। तदेव रिसर्च् नाम। रिसर्च् किल, तदेव रिसर्च् भवति। इदमित्थमिति न, एवं क्वान्टिटेटिव् मध्ये किमपि तत्त्वं तथा नास्ति। अद्य एवं भवति, अनन्तरं तद् भवति। क्वालिटेटिव् मध्ये तत्तु मया कथितं किल, शब्दस्पर्शरूपरसगन्धानाम् अधुनापि भवति, तथापि नैवपि आसीत्, अग्रेपि भविष्यति। इदम् अपेक्षितं भवति। एतादृशरूपेण यदि कुर्मः, पेरन् तद् जातं किल। अनन्तरमपि तेन कथितं कदा आरब्धम् इति। इदं वाक्यं कथयामि। कदा आरब्धं? कदा आगतम् इति। आगत्य 10 वर्षाणि जातानि इति कथितवान्। वाक्यं समीचीनमेव किल। आगत्य स एव कथितवान्, एवमेव कथितवान् किल। आगत्य 10 वर्षाणि जातानि। नाम क्या हुआ, मैंने मैं खाकर वो गया, ये ऐसा होता है क्या? जातानि कानि वर्षाणि, आगमनं केन कृतम्? अनेन कृतं। तर्हि कथमिदं भवति? अत्रापि कथं प्रयोगः जातः? एतादृशानि गयाचरण त्रिपाठी महोदयः एतादृशानि सर्वाण्यपि आनीय किमर्थम् एवं जातमिति भाषाविषये ते बहु शोधनं कृतवन्तः। कपिल सन्ति किल, कपिलदेवशास्त्री, तेषामपि तथा अनुप्रयुक्तव्याकरणम्। एतादृशेषु सन्दर्भेषु यदि वयं चिन्तनं कुर्मः तदानीं बहु सम्यक् भवति। इदमेव अन्वेष्टव्यं। तर्हि एतावत्पर्यन्तं किमपि आगताः, तदेव क्वान्टिटेटिव् बहवः सन्ति। 100 सार्ध-100 छात्राः अस्माभिः प्रशिक्षिताः। यः कोऽपि जातो वा इति आत्मपरीक्षणं कर्तव्यम्।
ये नियोजकाः यत्र सन्ति तेषामेव परीक्षणं कृत्वा आत्मनः भवन्तः अपि चिन्तयन्तु किं जातं नूतनं स्वीकृत्य कुत्रपि कियत्पर्यन्तं गतम् अस्माभिः नाम किं क्रियते तत् अहमपि 70 छात्राणां मार्गदर्शनं कृतवान् आगमनानन्तरं किञ्चित् कालानन्तरं कोर्स् वर्क् वा किमपि वा भवतु ते सर्वत्र अस्ति मस्ती मजे में रहते हैं एकवर्षानन्तरं पुनः किञ्चित् भवति 6 मासानन्तरं पुनः ते किमपि कुर्वन्ति अनन्तरं मासत्रयं भवति चेत् तेषां त्वरा आयाति मासत्रये त्वरा कथं कर्तव्यं प्लेगरिजम् अस्माकं शोधप्रबन्धाः ये सन्ति एकवारं पश्यन्तु एतेपि अस्मत् त्रिपाठीमहोदयाः तेपि तत्र आसन् शोधप्रबन्धेषु एकवारं पश्यन्तु ये शोधगङ्गायां गच्छन्ति चेत् अस्माकं शोधप्रबन्धानां कियन् मूल्यं भवति इति एकवारम् आत्मचिन्तनं कर्तव्यम् अर्थभागः प्राक्तनमेव भवतां एजुकेशनल रिसर्च मध्ये नाहं जाने साहित्य इतिहासः साहित्यस्य सम्प्रदायाः एते सर्वेपि तत्रैव भवन्ति अरे किमर्थम् इदमत्र लेखनीयं भो यद्यपेक्षितं तत् कर्तव्यं किल नास्ति मेनन् महोदयः बहुधा तत्र तिरस्तारणपूर्वकं ते कथयन्ति स्म इदं क्वालिटेटिव् भवति वा तर्हि अस्माकं तथैव जातम् इन्नोवेटिव् एंड इमिटेशन इनोवेशन एंड इमिटेशन ये इमिटेशन है इसको भी कॉपी करना है वही प्लेगारिज्म है ये प्लेगारिज्म जायते एव ये प्लेगारिज्म नास्ति इति किञ्चित् दर्शयति चेत् भवति वा आत्मनः वञ्चनं न करोतु भो मया नूतनमिदम् अन्विष्टं केनापि किमपि लिखितं तस्य सम्पादनं कृतम् अहं PhD जातः इत्युक्ते किं तथा भवति भवतः किमस्ति ज्ञायते किल तर्हि एकवारं पश्यन्तु एकं दर्शनेपि किञ्चित् उक्त्वा विरमामि तदस्ति किल निर्विकल्पज्ञानं निर्विकल्पकज्ञानमस्ति न वा इत्युक्ते यथा किञ्चिदिदमिति इत्युक्ते यथात्वेन किञ्चित्वेन तस्य च स्वरूपं ज्ञायते न वा नाम चेष्टुषां तत् यदा नारदः क्रमादभुं नारद इत्यबोधि सः शिशुपालवधे क्रमशः उपरि तेजःपुञ्ज इव किञ्चित् आकृतिरिव अनन्तरं स इव अनन्तरं मुनिरिव अनन्तरं नारदः इव पूर्वं यत् ज्ञानमस्ति तद् किञ्चित् स्वप्रकारक किञ्चित् विशेषकज्ञानम् अस्ति न वा तत् सविकल्पको वा निर्विकल्पको वा अस्ति किल विकल्पः तर्हि किं नास्ति सा जाति गुण क्रिया एतान् न सन्ति इति कृत्वा तथा कथयन्ति तत्र वस्तुस्थितिं कृत्वा तर्कताण्डवे व्यासतीर्थमहोदयैः निर्विकल्पज्ञानं नास्ति तैः खण्डितं यद्यपि प्राचीनैः कथितमपि खण्डितम् एतस्य नास्ति इति कथने अनेके दोषाः भवन्ति इति इतरदर्शनेषु बहु कथितं तेषां दोषाणां परिहरणमपि कृतम् एतादृशरूपेण वस्तु तदेव भवति फिजिकल भवतु यत्किमपि वा भवतु भवन्तः चिन्तयन्तु कथमेवं जायते अस्य तत्त्वं किमस्ति यद् ज्ञातव्यं किल बहु अन्वेष्टव्यं भवति यदि आतञ्चनं क्रियते चेत् दुग्धं दधि जायते आतञ्चनं केन कर्तव्यं नाम तक्रेण नास्ति चेत् किं कर्तव्यं मिर्चा भवति किल अर्धभागः तत्र दीयते चेत् आतञ्चनं भवति तत्र किं कार्यं करोति ज्ञातवान् वा तदपि द्रष्टव्यं किल एवं रूपेण इन्नोवेटिव् थिङ्किङ्ग् यदा आडिशन् कृते यदा जातं माता बहु ताडितवती अरे तत् सर्वमपि निकर् इत्यादिकं सर्वं नष्टं जातं किं कृतवान् इदमपि गतं तदपि गतं न अङ्गीकृतवान् न किमपि गणितवान् अग्रे गत्वा एतावत्पर्यन्तम् आनीतवान् तादृशं चिन्तनम् अपेक्षितं क्वालिटी भवतु क्वांटिटी अपि भवतु मम क्लेशः नास्ति यदि इंटरनेशनल सेमिनार कुर्मः वयं 5 एव भवामः 10 एव भवामः
धनस्य तत्र नास्ति, यतः ते आगच्छन्ति अस्माकमपि भवति, अस्माकमपि ये आगच्छन्ति तेषां कृते बहु गणनां कृत्वा किमपि तत्त्वं भवति वा? समाजः अधिको भवति चेत् किमपि तत्त्वं न भवति। तद् एकं भवति, एक एव तदेव भवति। सिंहे एक नाम वने सिंहः एक एव भवति। एतेषु सर्वेष्वपि एक एव तत्र शोधकर्ता भवति। बस् नो चेत् अस्माकं यानि ये शोधप्रबन्धाः सन्ति तथा एकवारं भवन्तः मदनसिंहं पृच्छन्तु, तान् पश्यन्तु कुत्र कुत्र कथम् अस्ति इति। एवं रूपेण प्रगर्जं कृत्वा कथमपि तत्र नास्ति इति कृत्वा एवं रूपेण आत्मवञ्चनं न कुर्युः। तस्मिन्नेव विषये अत्र महती चर्चा जाता। एतेषु अत्यन्तं तत्र एते शङ्करभट्टमहोदयानां शिष्याः अतीव तेषामेव मार्गदर्शने गच्छन्ति। यदा तु वेङ्कटराममहोदयः नाम यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवानीतिर्मतिर्मम, ये दोनों जहाँ रहेंगे वहाँ तो जरूर काम हो जाएगा। इन्हीं को जो अभिनंदन करते हुए ये है ना, मैंने हमारे त्रिपाठी जी का जो है अभी वो अधिकार का क्या होता है, कैसे अधिकारी बन जाए तो क्या होगा, इनका एक इच्छा होती है। मैंने जब तक शादी नहीं होती तब तक क्या होता है, शादी होने के बाद कुछ नहीं होता। एवमेव एते कुलसचिवमहोदयरूपेण गतवन्तः। न अस्ति, तत् पदं तु अस्ति एव, तथा नास्ति। तेषामपि अभिनन्दनं करोमि। एतत् सर्वमपि अग्रे स्थित्वा बहु दर्शितवती अस्माकं नारीशक्ति रमाश्री मैडम, तत्त्वपि नारीशक्तिः सा भवति लता मैडम। एताः सर्वाः अपि अभिनन्द्य, भवतः अपि अभिनन्द्य इदं चिन्तयन्तु, क्वांटिटी रिसर्च नापेक्षितं, क्वालिटी अपेक्षितं। एकं तत् नूतनं किमपि शोधयन्तु। नाम अधुना अहं कथयामि, भवतां ये निर्वेदग्लानिसङ्काक्षास्तथा सूयामदश्रमाः तेषाम् अध्यापनं कथं कर्तव्यम् इति भावः किल, भावः तेषाम् अध्यापनं भवानेव वेदो नाम कः भवति, अभिनयेन भवति। किन्तु अभिनयः कथमायाति, भावेन भवति। अयं भावः कः, कानिचन किं भवन्ति मेटाफिजिकल् वर्ड्स्, तेषां कृते कथं करणीयम्, इदं नूतनमिदं। तादृशं चिन्तनं कुर्वन्ति चेत् बालान् सम्यक्तया भवन्तः पाठयितुं शक्नुवन्ति। एवमेव मनोवैज्ञानिकदृष्ट्यापि बहु सम्यक् जायते। एकं पुस्तकमस्ति, काव्यशास्त्रीयभावानां मनोवैज्ञानिकम् अध्ययनं, ज्ञायते किल। नाम एवं वादिनि देवर्षो पार्श्वेऽपि तु रथोमुखी गणयाम, तत्र कः भावः कथम् आगतः द्रष्टव्यं किल। अस्तु, एतावता एवं रूपेण प्रथमतः यत् पठितं तस्य च पुनरालोडनं कर्तव्यम्। एतावत्पर्यन्तम् अस्माकम् इमिटेट् कृत्वा लेसन् प्लान् कृत्वा पाठयामः। अधुना इन्नोवेट् कृत्वा तत् करणीयं भवति इति अस्य सफलतायै वेङ्कटराममहोदयेभ्यः, एवमेव त्रिपाठीमहोदयेभ्यः, चन्द्रशेखरमहोदयेभ्यः पुनः अभिनन्दनं कृत्वा ऐ एम् वेरी ग्रेट्फुल् टु अवर् वेङ्कटरमणन् साहब, RC to participate in this year and blessed to deliver their messages. Thank you very much. वाक् प्रसादेन वयं धन्यः। महोदयेभ्यः हार्द्यं धन्यवादान् व्यहरामि। साम्प्रतम् अतिथीनां सन्माननं भविष्यति। सन्माननं कार्यं कारयन्ति डॉक्टर नरसिंहमूर्ति महोदयः। अस्माकम् आह्वानम् अङ्गीकृत्य अस्मिन् समारोहे
आगताः प्रोफेसर् वेङ्कटरमणन् महोदयः एते अस्मिन् समारोहे मुख्य अतिथिरूपेण सन्ति। एतावत्पर्यन्तम् एते महोदयाः अस्माकं कृते बहु मूल्ययुक्तविषयान् बोधितवन्तः। तेभ्यः अस्माकं विभागपक्षतः, कार्यशालायाः पक्षतः एवं विश्वविद्यालयपक्षतः च सम्माननं कर्तुम् अस्माकं कुलपतिवर्यान् प्रार्थयामि। फलादि स्मृतिचिह्नादि प्रदानेन सम्माननं कुर्वन्तु इति कुलपतिवर्यान् प्रार्थयामि। मुख्य अतिथिवर्यान् सम्मानयन्तु। राङ्कवम् धन्यवादाः आचार्येभ्यः। तदनन्तरम् अस्मिन् समारोहे सारस्वती अतिथिरूपेण समागताः अस्माकम् आचार्याः राधागोविन्दत्रिपाठी महाभागाः। एतेभ्यः सम्माननं कर्तुम् अस्माकं कुलपतिवर्यान् प्रार्थयामि। धन्यवादाः आचार्येभ्यः। तदनन्तरम् अस्मिन् समारोहे विशिष्ट अतिथिरूपेण कलै आर्सि महाभागाः समागताः। अरसि महाभागाः समागताः। ताभ्यः सम्माननं कर्तुम् अस्माकं कुलपतिवर्यान् प्रार्थयामि। वहारो एकमेकम् आराम। धन्यवादाः सर्वेभ्यः। अस्मिन् समारोहे अध्यक्षरूपेण सन्ति कुलपतिवर्याः। तेभ्यः सम्माननं कर्तुम् अस्माकं कार्यशालायाः निदेशकाः वेङ्कटराव महोदयान् एवमेव मुख्य अतिथि महोदयान् एवमेव संयोजक महोदयान् च प्रार्थयामि। राङ्कवादि प्रदानेन सम्मानं कुर्वन्तु।
धन्यवादाः सर्वेभ्यः। तदनन्तरम् अस्माकं विश्वविद्यालयस्य कुलसचिवाः ताभ्यः सम्माननं कर्तुम् अस्माकं शिक्षासङ्घाय प्रमुखाः लता महाभागां प्रार्थयामि। फलादिप्रदानेन सम्माननं कुर्वन्तु। धन्यवादाः। एवमेव अस्याः कार्यशालायाः निदेशकाः आचार्याः वेङ्कटराव महोदयाः सन्ति। एतेषां सम्माननं कर्तुम् अस्माकं कुलपतिवर्यान् प्रार्थयामि। एवमेव अस्माकं शिक्षाविभागस्य सङ्घाय प्रमुखाः लता महाभागाः सन्ति। एतासां सम्माननं कर्तुम् अस्माकं कुलसचिवं प्रार्थयामि। लता महाभागानां सम्माननं कुर्वन्तु इति। एवमेव अस्याः कार्यशालायाः संयोजकाः सन्ति प्रोफेसर् आर् चन्द्रशेखर महोदयः सन्ति। एतेषां सम्माननं कर्तुम् अस्माकं सारस्वत अतिथिरूपेण सन्ति त्रिपाठी महोदयम् एवमेव कुलपतिवर्यान् च प्रार्थयामि। अग्रे अस्याः कार्यशालायाः सहसंयोजकरूपेण स्थिताः अलोक मंडल महोदयः आगच्छतु। महोदयानां सम्माननं कर्तुं कुलपतिवर्यान् एवमेव अतिथिवर्यान् प्रार्थयामि। इसके बाद एवमेव सहसंयोजकरूपेण लक्ष्मणकुमार महोदयाः सन्ति। एतेषामपि सम्माननं कर्तुम् आचार्यान् कुलपतिवर्यान् एवमेव अतिथिवर्यान् च प्रार्थयामि।
एवमेव सह संयोजकरूपेण डॉक्टर जयंत नुनिया महोदयः आसन्। एतेषामपि सम्माननं कर्तुम् आचार्यान् प्रार्थयामि राङ्कवादिप्रदानेन। आदिननायक महोदय सन्ति वा अत्र? सह संयोजकः अस्माकं उमा नरसिंहमहोदयानाम् अपि सम्माननं कर्तुं VC महोदयं प्रार्थयामि। इदानीं बहिस्तात् अस्यां कार्यशालायाम् आगताः सहायक आचार्यरूपेण सन्ति। तेषां नामानि क्रमशः सूचयामि। तेषामपि सम्माननं कर्तुम् आचार्यान् प्रार्थयामि। प्रथमे डॉक्टर सुशान्त होता शीघ्रम् आगच्छन्तु। सुशान्त होता। ओके सर। ओके सर। एवमेव अग्रे डॉक्टर विद्याधर प्रबलाः आगच्छन्तु। आचार्यान् प्रार्थयामि एतेषामपि राङ्कवादी प्रधानेन स्मृतिचिह्न प्रधानेन सम्माननं कुर्वन्तु इति। अग्रे मदन सिंह डॉक्टर मदन सिंह महोदयः आगच्छन्तु। एवमेव आचार्यान् प्रार्थयामि एतेभ्यः सम्माननं कुर्वन्तु। प्रमाणपत्रं तदनन्तरं मृत्युञ्जय डॉक्टर मृत्युञ्जय चक्रवर्ती महोदयः सिद्धः भवतु। डॉक्टर मृत्युञ्जय चक्रवर्ती महोदयः शीघ्रम् आगच्छन्तु। आचार्यान् प्रार्थयामि एतेषां सम्माननं कर्तुम्। तदनन्तरं सिबासिस् पागल महोदयः शीघ्रं सिद्धः भवन्तु। तदनन्तरं सिबासिस् पागल महोदयः डॉक्टर सिबासिस् पागल। फणिप्रसाद डॉक्टर वी फणिप्रसाद शीघ्रम् आगच्छन्तु। आचार्यान् प्रार्थयामि एतेषां सम्माननं कुर्वन्तु।
तदनन्तरम् अस्माकं शिक्षाविभागतः आचार्याः प्रोफेसर् दक्षिणामूर्तिमहोदयान् प्रार्थयामि मञ्चे आगच्छन्तु। एवमेव आचार्याणां सम्माननं कर्तुं कुलपतिवर्यान् प्रार्थयामि। तदनन्तरम् अस्माकं विभागस्य आचार्याः सच्चिदानन्द महोदयाः आगच्छन्तु। महोदयः आचार्यान् अस्माकं कुलपतिवर्यान् प्रार्थयामि एतेषां सम्माननं कुर्वन्तु। 10 दिनानि एते आचार्याः अत्र समागताः उपविश्य कार्यशालायां सम्यक्। तदनन्तरं महोदय अस्माकं शिक्षाविभागस्य डॉक्टर वैष्णवी महाभागाः आगच्छन्तु। तासामपि सम्माननं कर्तुं प्रार्थयामि। एवमेव सीताराम महोदयाः, शेखर रेड्डी महोदयाः, डॉक्टर शेखर रेड्डी महोदयाः शिक्षा विभागस्य भागग्रहणं कृतवन्तः। एतेषामपि सम्माननं कर्तुम् आचार्यान् प्रार्थयामि। तदनन्तरम् अस्माकं शिक्षा विभागस्य डॉक्टर दत्तात्रेय महोदयः आगच्छन्तु। महोदयान् प्रार्थयामि एतेषां सम्माननं कुर्वन्तु। शिक्षा विभागस्य डॉक्टर सीताराम महाभागाः आगच्छन्तु। तदनन्तरं शिक्षा विभागस्य डॉक्टर कुमार महाभागाः शीघ्रम् आगच्छन्तु। डॉक्टर माधवराव महोदयः आगच्छन्तु। डॉक्टर चारुकेश महोदयाः आगच्छन्तु। डॉक्टर सुजन विश्वास महोदयाः आगच्छन्तु। डॉक्टर श्रीनिवास महोदयाः आगच्छन्तु।
एवं एवं रूपेण आचार्येभ्यः हार्दान् धन्यवादान् प्रकटीकरोमि। तदनन्तरं शोधछात्राः सन्ति, तेषां प्रमाणपत्राणां वितरणं भवति। तस्मिन् विषये जयन्त महोदयः अत्र सूचनां दास्यति। प्रथम अस्ति प्रकाश गायन महोदयः, मुकेश विश्वास, प्रतिभा साहू, विनायक, गायत्री पंडा, सोमेन भट्टाचार्य, ब्रह्मानंद प्रधान, रोजालिन बेहरा, गणेश आचार्य, टी शिव रामकृष्ण, गीता रानी बारिक, मणिकंठा, सुजय श्रीनिवास राव, दुर्गी श्रीनिवास राव, दुर्गा प्रसाद पंडा, अनंतरम तन्मय खारा है उसको, मेनका बरई, मेनका नागया हिरेमठ, नेक्स्ट निनुआ राम, अनंतरम शंकर दत्त जोशी, गणेश भट्ट, शुभो चौनी, शुभश्री महंती, लक्ष्मीकांत भट्ट, जयश्री बारिक, टीके राम मिश्रा, नीता, चंदन पॉल, चंदन पॉल, सीताराम शर्मा,
नलेंद्र सिद्धगल सिद्धल, सुजाता मंडल, योगेश्वर शाह, दीपक नागदा, अरुण विश्वास, प्रियंका सेठ, मौसमी पंडा, उमा मन्ना, इतोपि केचन छात्राः शोधछात्राः सन्ति, तेषां कृते प्रमाणपत्राणि न प्राप्तानि, एतेषां कृते अनन्तरम् अस्माभिः दीयते। तदनन्तरम् इतोपि महोदय एकनिमेषः इतोपि अस्माभिः स्वीक्रियते। अस्माकं 10 दिनात्मककार्यशालायां श्रीकान्त् एवम् इतोपि चेतन् 10 दिनानि वीडियो रेकार्डिङ्ग् आदि कृत्वा सहयोगदानं कृतवन्तः। तेषां कृते फलदानेन ओके सर, వాళ్ళు పిలిచేది సార్. एकवारं श्रीकान्त् आगच्छतु. कुलपतिवर्यान् प्रार्थयामि श्रीकान्त् महोदयं सम्मानं कुर्वन्तु फलदानेन. एवमेव वीडियो रेकार्डिङ्ग् आदि कृतवन्तः चेतन् महोदय अपि आगच्छन्तु, तेषामपि सम्माननं कर्तुम् आचार्यान् प्रार्थयामि. तदनन्तरं फोटो सेशन् भवति. प्रथमे सहायक आचार्याः सर्वेपि, क्षम्यतां, सर्वेपि विभागीयाः सर्वेपि मञ्चे आगच्छन्तु फोटो छायाचित्रनिमित्तम्. आचार्याः, सहायकाचार्याः, सह आचार्याः सर्वेपि आगच्छन्तु. भवन्तः अपि आगच्छन्तु. शोधछात्राः सर्वेपि आगच्छन्तु शीघ्रं. वाಯ್ಸ್ प्रथमे बालकाः आगच्छन्तु.
लोक जी, लोक जी। आगच्छतु। बालिकाः शोधछात्राः सर्वेपि आगच्छन्तु, सर्वाः। शिक्षा आचार्य छात्राः शीघ्रम् आगच्छन्तु। सह संयोजकाः मञ्चे आगच्छन्तु, एकं छायाचित्रं स्वीकर्तुम् इच्छामः महोदय। बहिस्तात् अनुसन्धानछात्राः ये आगताः ताः अपि आगच्छन्तु। इत्युक्ते अन्यस्मिन् विश्वविद्यालये कलाशालायां च कार्यं कुर्वन्तः सन्ति इति बहिस्तात् इति उक्तम्। सर् अस्माभिः विस्मृतः एकः अस्याः कार्यशालायाः बहु सहयोगदानं कृतवान् कार्तिक् महोदयः आगच्छन्तु, एतेषाम् अपि फलादिप्रदानेन किञ्चित् सम्माननं कुर्वन्तु। इतः परम् अस्याः कार्यक्रमस्य विषये जयन्त् महोदयः सूचयिष्यन्ति।
धन्यवादः नरसिंहमहोदय। अधुना धन्यवाद समर्पणं करिष्यन्ति कार्यशालायाः संयोजकाः नानाशास्त्रनिपुणाः अनुसन्धाने पारङ्गतः आचार्य आर चन्द्रशेखर महोदयाः। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अधिमञ्चे विराजमानेभ्यः अस्माकं कुलपतिभ्यः आचार्य JSR कृतभ्यः ये विद्वत्तलजाः सन्ति तेभ्यः अग्रे आसीनाः सन्ति अस्माकमेव अध्यापकाः छात्राश्च। वयं कार्यक्रमस्य अन्तिमघट्टे स्मः। शैक्षिक सेवारतशिक्षकशिक्षाकेन्द्रस्य केन्द्रद्वारा आयोजिते शैक्षिक अनुसन्धानविधिविषये द्विसप्ताहात्मिक कार्यशालायाः अन्तिमघट्टे तत्र आदौ यस्य कस्यापि अनुष्ठानस्य अथवा संस्थायाः विकासस्य कृते द्वौ पुरुषौ अतीव मुख्यौ भवतः। वस्तुतः विश्वविद्यालयस्य तत्र प्रथमः भवति अस्माकं कुलपतयः। एते भवन्ति अतीव सरलाः प्रेरणादायकस्य। यदा यदा अस्माकं विश्वविद्यालये कार्याणि चलन्ति चेत् इमे भवन्ति। केवलम् अनुसन्धानविषये एव न, परं शैक्षिककार्याणि यानि प्रचलन्ति अधुना विभिन्नविभागेषु तानि सर्वाण्यपि कार्याणि एतेषां प्रेरणया एव चलन्ति। वयं सर्वे कक्षायां पाठयामः, तत्तु अस्माकं दैनन्दिनकार्यं। परन्तु तद्विहाय संगोष्ठ्यः वा भवतु, कार्यशालाः वा भवन्तु, इतरकार्याणि वा भवन्तु, अध्यापकानाम् अन्तर्निहितशक्तयः तदानीमेव बहिरायान्ति। वयं पाठयामः, छात्राः शृण्वन्ति, कथं पाठयामः इति छात्रः जानाति, तत्र विषयः अस्ति वा न वा इति सः एव जानाति। यदा एतादृशकार्यक्रमेषु वयं भवामः तदानीम् अस्माकं मनसि याः भावनाः भवन्ति ता सर्वापि बहिरायान्ति। ते तदेव कृतवन्तः। इतः पूर्वम् अस्माकं कुलपतयः आसन् अस्माकं मुरलीधरशर्माणः। ते प्रतिसप्ताहम् अध्यापकानां कृते एकं कार्यक्रमं स्थापितवन्तः। तत्र सर्वेपि अध्यापकाः आगत्य भागं गृहीतवन्तः। परम् एतेषां कार्यकाले किञ्चित् वैशिष्ट्यम् अस्ति। एतादृशकार्यक्रमेषु यदि सर्वेपि अध्यापकाः भागं ग्रहीष्यन्ति तदानीं केवलं शास्त्रेषु न इतरविषयेषु अपि अनुभवः आयाति इति। तत् मनसि निधाय मया किं कृतम् इत्युक्तौ अस्मिन् पर्याये ये नूतनतया नियुक्ताः आसन् अध्यापकाः तेभ्यः अवकाशः कल्पितः अस्माकं निर्देशकानाम् आदेशानुसारम्। अस्माकं विश्वविद्यालयस्य औन्नत्यर्थं कटिबद्धाः भवन्ति अस्माकं कुलपतयः। तादृशानां अपरकालिदासानां तथैव महामहोपाध्याय बिरुदाङ्कितानाम् आचार्याणां गोल्लपल्ली शिवरामकृष्णमूर्तिमहोदयानां कृते विद्यालयपक्षतः, विभागपक्षतः, कार्यशालायाः अस्याः पक्षतश्च सर्वेषां पक्षतश्च हार्दान् धन्यवादान् वितरोमि। तथैव कुलसचिवाः एताः यदा कुलपतिरूपेण आगताः आसन् तदानीम् आरभ्य बहुषु विषयेषु मया परिशीलनं क्रियते। अतीव सरलाः भवन्ति। सद्यः दूरवाणी कृते सत्यपि आगत्य अहं करोमि इति कथयति। अतः इदानीम् अयं कार्यक्रमः सफलः इत्युक्तौ यद्यपि भगवान् भवति अस्माकं कुलपतिः, पूजारी भवति अस्माकं कुलसचिवः। तस्याः अनुमतिं विना कार्यक्रमस्य सञ्चालनं दुष्करम्। अतः तासां कृतेपि अस्य कार्यक्रमस्य पक्षतः हार्दाः धन्यवादाः वितीर्यन्ते। अनन्तरम् अत्र वर्तन्ते अस्माकं विशिष्ट अतिथयः।
आचार्याः वेङ्कटरामन् महोदयाः मासत्रयात् प्राग् अहं तत्र गतवान् तत् परीक्षाकार्यार्थमेव ते एव संकायप्रमुखाः आसन् शिक्षाविभागस्य अतीव सारल्यं प्रदर्शितवन्तः कार्यक्रमः सुचारुरूपेण कथं सम्पादनीयः इति तान् दृष्ट्वा किञ्चित् ज्ञातवान् अहम् अनन्तरम् अस्माकं कुलपतिः उक्तम् एतान् आह्वयन्तु इति यदा अहम् आहूतवान् सद्यः ओम् इति उक्तवन्तः अल्पे एव समये ते सुदूरात् आगताः सन्ति अनन्तरम् ICT विषयस्य आयोजनम् अत्र न कृतम् अयं विषयः अत्र न समावेशितः इति वस्तुतः अस्माभिः केवलम् अनुसन्धानस्य विहङ्गवीक्षणं कृतं सर actually what you told is right but due to time constraint we cannot accommodate all the topics with related to educational methodology. And you have pointed one more thing, international conferences are to be organized, international workshops are to be organized, certainly in the near future, with the able guidance of our Vice Chancellor and with the guidance of our Registrar and with the help of all the department faculty, will certainly run the show. Certainly, sir, you will also be invited for. So, on behalf of our university, on behalf of the in-service center, and on behalf of all the participants here, we thank you very much for having graced the occasion and made this program a great success. Thank you. Anantaram, अस्माकं सुपरिचिताः विषयविशेषज्ञाः सन्ति कुमरन् महोदयाः तान् वयम् आहूतवन्तः तैः उक्तं मम स्वास्थ्यं सम्यक् नास्ति आगन्तुं न शक्नोमि चिन्ता मास्तु अन्या एका विषयविशेषज्ञा वर्तते तस्याः सेवां भवन्तः गृहीतुं शक्नुवन्ति इति तस्याः विषय उपस्थापन विधिः कथम् आसीत् इति भवद्भिः सर्वैरपि दृष्टम् अनुभूतं च तादृशाः भवन्ति कलै अरसि महाभागाः ताभ्यः अपि सेवारत शिक्षक केंद्र पक्षतः कार्यशाला पक्षतः सर्वेषां पक्षतश्च हार्दान् धन्यवादान् वितनोमि अस्माकमेव मित्रमनयः सरलाः प्रशासने कुशलाः दक्षाः सर्वैः सह कथं वर्तितव्यम् इति ज्ञानम् एतेषां वर्तते अतः एव अग्रे अग्रे चलन्तः सन्ति ताभ्यः अस्माकं राधा गोविंद त्रिपाठी महोदयाः वैदिक विश्वविद्यालयस्य कुलसचिवाः वस्तुतः ये अत्र अभविष्यन् अहम् अन्यत्र भवामि स्म ते नासन् इति कारणात् मया अवकाशः प्राप्तः तदपि एकं कारणम् अतः तेभ्यः अस्माकं राधा गोविंद त्रिपाठी महोदयभ्यश्च विश्वविद्यालय पक्षतः कार्यशालायाः पक्षतश्च हार्दान् धन्यवादान् तथैव अस्माकं निदेशकाः अस्य कार्यक्रमस्य आधारभूताः भवन्ति सेवारत कार्यक्रमस्य निदेशकाः भवन्ति यद् धनम् आयाति तस्य व्ययः अस्माभिः करणीयः तदपि उपयोगाय तर्हि तेषां मनसि आसीत् कस्मिन् विषये अस्माभिः कार्यशाला आयोजनीया यथा अस्माकं कुलपतिभिः उक्तं फैकल्टी डेवलपमेंट प्रोग्राम भवन्तः चालयन्ति वा इन सर्विस प्रोग्राम भवन्तः चालयन्ति वा नो चेत् तर्हि अस्माकं समस्या महती समस्या आगता यदा एतैः पृष्टमासीत् एतद् धनं किमर्थं दत्तं तस्य सदुपयोगः अस्माभिः करणीयः इति यदा ते आदिष्टवन्तः तदानीम् अवाभ्यां चिन्तितं किं करणीयं नूतनं चिन्तनम् अस्माभिः स्थापितं कार्यशालां सञ्चालयामः येन सर्वेपि उपयुक्ताः भवन्ति इति विचिन्त्य तेषाम् अनुमतिं स्वीकृत्य अस्माभिः अयं कार्यक्रमः सञ्चालितः तत्र विशेषधन्यवादान् तत्र तेभ्यः अपि देयं भवति अतः कार्यशालायाः निदेशकेभ्यः अस्माकं मित्रवर्येभ्यः वेङ्कटराम महोदयेभ्यः हार्दान् धन्यवादान् सर्वेषां पक्षतः वितनोमि सत्यं तत्तु सम्यक् ते पालयन्ति असकृत् मम चिन्तनं भवति सभासु संगोष्ठीषु किमर्थं स्यूतः दीयते वस्तुतः अस्माकं विश्वविद्यालये उपायनम् एवं दत्ते सति सर्वं निक्षिप्य ज्ञेतुम् एकः स्यूतः अपेक्षितः इति कारणात् तत्र अनन्तरं मूल्यं पश्यन्ति अस्माकं निदेशकाः यत् उपायनं अस्माभिः दीये
दीयते तत् उपयोगाय स्यात् इति। अतः तदनुसारम् अस्माभिः किं बेङ्गलूरुतः आनीतं वर्तते, अनन्तरं मोमेण्टोस् यत् कारितं तैः तद् मुम्बैतः तद् आनीतवान् अस्माकं छात्रः फणिप्रसादः। सः मुम्बय्यामेव वसति इति कारणात् शीघ्रम् आनेतव्यम् इति कारणात् सः दूरात् आगत्य तदपि एषः सहकारं दत्तवान्। तदनन्तरं भवन्ति वस्तुतः यः विषयः अस्माभिः स्वीकृतः कार्यशालायाः कृते तत् अतीव महत्त्वपूर्णं वर्तते। अस्माकं कुलपतिभिः उक्तं वर्तते क्वालिटेटिव् रिसर्च् क्वाण्टिटेटिव् नूतनं तत्र एतैः निर्वचनं दत्तं। क्वालिटेटिव् इत्यस्य अर्थद्वयम्, अनुसन्धानविषये क्वालिटेटिव् भिन्नं, यत् कार्यम् अस्माभिः क्रियते तत्र क्वालिटी भवेत् इति, गुणवत्ता अपेक्षिता इति। वस्तुतः एतावद्धनम् अस्माभिः व्ययीक्रियते, कः लाभः? ज्ञानार्जनार्थमेव। ये नूतनतया आगताः अस्माकं शोधच्छात्राः, ये नूतनतया प्रविष्टाः अस्माकं सहायकाचार्यः, अनन्तरम् अस्माकं संस्थाने वा भवतु, अनन्तरं LBS मध्ये भवतु, ये नूतनतया नियुक्ताः तेभ्यः उपयोगाय स्यात्। अवगतम्? इदानीं सर्वे तत्र अनुसन्धानकार्यं कुर्वन्तः सर्वे मार्गदर्शकाः जाताः। तत्र ज्ञानम् अतीव मुख्यं। तद्विना यतैः उक्तं वर्तते अस्माकं ग्रन्थालये एव भवतु, अस्माकं विभागीय ग्रन्थालये वा भवतु, ये शोधग्रन्थाः सन्ति चर्वितचर्वणं पिष्टपेषणमेव। चर्वितचर्वणं ये विषयाः पूर्वम् अस्माकम् अग्रजैः स्वीकृतं स एव विषयः किञ्चित् परिवर्त्य यथा तथं स्वीकृत्य अस्माभिः समर्प्यते। लाभः रिसर्च् एथिक्स् अपेक्षते। प्लग्यारिसम् इति आगतं वर्तते, तस्य निवारणम् अस्माभिः करणीयम् इति हेतोः सर्वे यदि ज्ञानिनः भवन्ति तेपि तेषाम् उन्नतिर्भवति, अन्ततो गत्वा अनुष्ठानस्य विश्वविद्यालयस्यापि प्रगतिः भवति इति विचिन्त्य सर्वान् ये विषयविशेषज्ञाः आगताः सन्ति अत्र अतीव निपुणाः दक्षाः तादृशान् अस्माभिः आहूतं वर्तते। यदा अस्माभिः आहूतं सद्यः तिरुपतिः चेत् वयम् आगच्छामः, तेषां दर्शनमपि अस्माभिः न कारितं, तत् सत्यं। यतोहि समयाभावः न केवलं तत्र सा प्रक्रिया अतीव दीर्घा प्रक्रिया भवति। अतः येषां तत्र भगवतः श्रीवेङ्कटेश्वरस्य दर्शनं न जातम् अन्यथा मा चिन्तयन्तु, भवन्तः सर्वेपि वेङ्कटेश्वर स्वामिनः कृपाकटाक्षात् अनुगृहीताः, अन्यथा मा चिन्तयन्तु। अस्मिन् कर्मणि अस्याः कार्यशालायाः कृते केवलं 5 पाण्डवाः एव न कारणीभूताः, अस्माकं विभागे ये अध्यापकाः सन्ति परोक्षतया अपि बहु कार्यं कृतवन्तः। यथा वैष्णवी वा भवतु, सीतारामः वा भवतु, कुमार बागेवाडिमठ वा भवतु, परन्तु सम्मुखे न सन्ति, सम्मुखे न परं तेषां योगदानम् अस्माकं विश्वविद्यालये बहूनि कार्याणि असकृत् चलन्ति। नूतनाः एव अपेक्षिताः भवन्ति, युवानः भवन्तः वेगेन, अहं तु धावितुं न शक्नोमि, परन्तु वेगेन धावितुं भवन्तः एव समर्थाः इति कारणात् सर्वत्र भवन्तः भवन्ति इति कारणात् यत् अस्माकं विश्वविद्यालयस्य कार्यम्, अस्माकं विभागस्य कार्यम्, अस्माकं शिक्षा कार्यशालायाः केन्द्रस्य कार्यम् इति चिन्त्य सर्वेषां योगदानम् अत्र वर्तते। अतः सर्वेपि भवन्तः धन्यवादार्हाः। येषाम् उपस्थितिः विना कार्यक्रमः सफलः नैव भवति, ते भवन्ति अस्माकं शोधच्छात्राः। प्रतिदिनं सा उक्तवती अहम् आगत्य अत्र उपविशामि इति, अहमत्र अस्मि वा इति द्रष्टुं भवताम् आगमनं मुख्यं भवति। नो चेत् कथम् अहं ज्ञातुं शक्नोमि अहम् आगतवान् इति भवन्तः कथं ज्ञास्यन्ति? भवत्यः सर्वाः वा सकाले आगत्य 9:30 आगत्य सम्यक्तया श्रुत्वा उच्यते शिष्यादि चेत् पराजयम्। यदा यदा अस्माकं छात्राः प्रश्नान् पृच्छन्ति मम मनसि आनन्दः जायते। तेन किं कारणं किम् इत्युक्ते ते सम्यक्तया कदा अस्माकं तु संशयः आयाति यदा शृणुमः, यदा कार्यं कुर्मः। अहम् उपविष्टवान्, किमपि न कृतवान्, मम योगदानं किमपि नास्ति। अत्र सर्वेषाम् अत्र विद्यमानानां विभागीय अध्यापकानां सह संयोजकाः सन्ति, तेषामेव योगदानम् अधिकं वर्तते। अतः अस्माकं सह संयोजकेभ्यः, शोधच्छात्रेभ्यः सर्वेभ्यश्च धन्यवादान् वितनोमि।
अनन्तरं प्रतिदिनम् अस्माभिः फेस्बुक् मध्ये स्थाप्यते अहमत्र आसम् अहं कारणीभूताः भवन्ति अस्माकं चेतन महाभागः। तथैव श्रीकान्तः प्रतिदिनं चित्राणि स्थापयति, वयं फेस्बुक् मध्ये वा वाट्साप् मध्ये वा स्थापयामः। अनन्तरं मातुः वात्सल्यम् अस्माभिः प्राप्तं, मातुः अनुग्रहः अस्माभिः प्राप्तव्यः। अस्माकं लता महाभागा सा किं करोति, प्रतिदिनं तत्र गत्वा पाठयति, यदा यदा समयः भवति अत्र आगत्य परिशीलयति सर्वे सन्ति वा इति। ताभ्यः मातृकल्पेभ्यः अस्माकं विभागपक्षतः हार्दान् धन्यवादान् वितनोमि। अनन्तरं यथा मया कुलपतीनां सविधे उक्तम् आसीत्, भवन्तः 10 दिनानि अत्र कार्यशालां चालयन्ति चेत् के पाठयिष्यन्ति तत्र। अहम् उक्तवान् अस्माकम् अध्यापकः तत्र गत्वा प्रतिदिनं स्वीयां कक्षां तत्र स्वीकृत्य पाठितवन्तः। यदा तत्र कक्षा न भवति तदा आगत्य श्रुतवन्तः, यत् श्रुतं तत्र तेषां मनसि चिरं तिष्ठति इति मम अभिप्रायः वर्तते। तत् सत्यं, प्रतिदिनं 6:30 गृहात् आगच्छामि, यतोहि इंटर्मीडियेट् परीक्षाः भवन्ति इति कारणात् जनसम्मर्दः अधिकः भवति। पुनः रात्रि 7:00 8:00 अस्माकीनाः कार्यं कृतवन्तः तेभ्यः। तथैव अस्माकं कार्तिक् महोदयः, तस्यापि परीक्षा चलति, प्रतिदिनं परीक्षां विलिख्य सद्यः आगच्छति, पठति वा न। परन्तु यद्यपि व्यस्तः सन् यदा कदापि वयं दूरवाणीं कुर्मश्चेत् तत् कार्यं कृत्वा सः आनयति। तथैव ये बाह्याः विशेषज्ञाः आगताः तेषां बिल् प्रतिदिनं पश्यतु, बिल्लिङ्ग् सम्यक् भवति, स्वः समर्पणीयस्य स्वः एव समर्पयितुं शक्नोति। तथा तत्र दक्षः भवति, अनन्तरं कर्मठः भवति, सर्वदा मन्दस्मितः भवति। यः कोऽपि वा अध्यापकः छात्रः वा कथयतु सद्यः ओम् इति कृत्वा तस्य कृते विशेषधन्यवादाः मया दीयन्ते। अन्येभ्यः प्रत्यक्षतया परोक्षतया ये अध्यापकाः वा छात्राः वा अद्य वा सहकृतवन्तः तेभ्यः सर्वेभ्यश्च हार्दान् धन्यवादान् वितीर्य विरमामि। धन्यवादाः। कार्यशाला येषां विना भवितुं न अर्हन्ति, ते तु अस्माकं कार्यशालायाः संयोजकः आचार्य चन्द्रशेखर महोदयाः। ते कार्यशाला व्याजेन अहर्निशं कार्यं कृतवन्तः। यदा कदापि वयं दूरवाणी कृत्वा किमपि सूचितवन्तः, तस्मिन् समये झटिति महोदयाः समाधानं दत्तवन्तः। तेभ्यः महोदयेभ्यः धन्यवादं व्याहरामि। अधुना शान्तिमन्त्रेण सभा समापनं कुर्मः।